ವೇदಘೋषेण कार्यक्रमः आरभ्यते। वेदघोषं करिष्यति पूर्णप्रज्ञविद्यापीठस्य अध्यापकः सत्यनारायणमहाभागः। श्रीगुरुभ्यो नमः। हरिः ओम्। भद्रं कर्णेभिः शृणुयामदेवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्वस्तवागुंसस्तनूभिः व्यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। हरिः ओम्। अत्र माध्याह्निके सत्रे विशिष्टाद्वैत सिद्धान्तरीत्या ईक्षत्यधिकरणस्य प्रथमसूत्रार्थकः तस्य अर्थस्य सूत्रानुगुण्यम् अस्ति नम इति विचारयन्ति पण्डितवर्याः रामानुज ताताचार्यमहाभागाः। ततः द्वैतभाष्योपरि तत्त्वमार्ताण्डे द्वैतभाष्योक्तसूत्रार्थः सूत्र अक्षर अनुगुणः न भवति, किञ्च द्वैतदर्शने ब्रह्मणः सर्वशब्दवाच्यत्वोक्तिः विफला इत्येते केचन आक्षेपाः तत्त्वमार्ताण्डे निर्दिष्टाः। तेषाम् आक्षेपाणां यथार्थम् अनुवादः क्रियते पण्डित देवनाथाचार्यमहाभागेन। तस्य विमर्शः अन्ततः प्रोफेसर् हಯವದನ पुराणिकमहाभागेन क्रियते। प्रथमं यथाशक्ति ताताचार्याः स्वीय सिद्धान्तं सूत्रारूढं कुर्वन्तु इति प्रार्थये। गुरुभ्यस्तद्गुरुभ्यश्च नमो वागमधीमहे वृणीमहे तत्राद्यो दंपती जगतां पति। नमस्सभायै। अद्य वाक्यार्थविचारगोष्ठ्यां विशिष्टाद्वैतमतरीत्या ईक्षत्यधिकरण प्रथमसूत्रार्थवर्णनं सूत्रघटक पदानां सार्थक्यञ्च वक्तव्यं भवति। सभापतीनाम् आज्ञया सा यथाशक्ति अहं प्रयतिष्ये। इदं तु ब्रह्मसूत्रेषु प्रथमाध्याये प्रथमपादे पञ्चमं सूत्रम्। इतः प्राक् 4 सूत्राणि शास्त्रारम्भसमर्थनार्थानि। इदं ब्रह्मजीवामृतशास्त्रम् आरम्भणीयं वा इति विचारं प्रवर्त्य अनारम्भणीयमिति पूर्वपक्षः, आरम्भणीयमिति सिद्धान्तस्य सदुद्धिसूत्रैः कृतः। तत्र इतः परम् ईक्षत्यधिकरणादारभ्य शास्त्रारम्भः इति अस्माकं कर्मः। तत्र प्रथमाध्याये कारणत्व अयोगव्यवच्छेदः ब्रह्मणः चिरचिद्विलक्षणस्य ब्रह्मणः चेतनाचेतनाभ्यां विलक्षणस्य ब्रह्मणः जगत्कारणत्व अयोगव्यवच्छेदः प्रथमपादे क्रियते। अवशिष्टेषु 3 पादेषु अन्ययोगव्यवच्छेदः। ब्रह्मणः चेतनाचेतनविलक्षणस्य ब्रह्मणः जगत्कारणत्वम् अभ्युपगम्य एतादृशं जगत्कारणत्वं ब्रह्मणः अन्यस्य प्रधानादेरिति विद्यते इति आशङ्क्य अन्ययोगव्यवच्छेदः क्रियते इति व्यवस्था वर्तते। पादव्यवस्था तन्मतानुसारेण कयाचन रीत्या कृता वर्तते। अत्र प्रथमसूत्रे जिज्ञास्यतया ब्रह्मणः उद्देशः कृतः। द्वितीयसूत्रे ब्रह्मणः जगत्कारणत्वं लक्षणमित्युक्तम्।
तृतीयसूत्रे एतादृशस्य जगत्कारणस्य ब्रह्मणः अनुमानसिद्धत्वात् तत्र शास्त्रं प्रमाणं न भवति, अत्रार्थे शास्त्रम् अर्थवति इति न्यायात् इत्याशङ्क्य अत्र अनुमानेन ईश्वरः न सिद्ध्यति, शब्दशास्त्रेणैव सिद्ध्यति इति निरूपणं कृतम्। तदनन्तरं चतुर्थे सूत्रे प्रवृत्त्यनिवृत्ति अन्वयविधुरस्य ब्रह्मणः विचारित्वं सम्भवति पुरुषार्थपर्यवसानाभावात्। प्रवृत्तिनिवृत्तियोग्यानां कर्मणामेव यथा स्वर्गादिपुरुषार्थपर्यवसानं दृश्यते तद्वत् सिद्धस्य ब्रह्मणः प्रवृत्तिनिवृत्तियोग्यता विरहात् तज्ज्ञानेन पुरुषार्थो न भवति इति पुरुषार्थपर्यवसानाभावात् इदं शास्त्रमनारम्भणीयमिति शङ्कायाम्। तत्र ब्रह्मणः स्वतः पुरुषार्थत्वमस्ति, निरस्य आनन्दरूपस्य ब्रह्मणः आनन्देन किल परमः पुरुषार्थः, अतः आनन्दरूपस्य ब्रह्मणः प्रतिपादनात् सिद्धत्वे इति पुरुषार्थपर्यवसानमस्ति इति तदेव तत् समन्वयादिति सूत्रे तत्र तत् इति शब्दस्य अद्वैतिनां द्वैतिनां च मते ब्रह्म इत्यर्थः। अत्र तु तत्तु नाम शास्त्रयोनित्वम्, पूर्वसूत्रे शास्त्रयोनित्वम् उक्तमिति कृत्वा तत्त्वदेन शास्त्रयोनित्वं दृश्यते। शास्त्रयोनित्वं तु ब्रह्मणः भवति समन्वयात्, वेदान्तेषु पुरुषार्थतया ब्रह्मणः अन्वयात् इति तत्र उक्तम्। इदानीं तु एवं रीत्या तत्र आरम्भणीयते समर्च्यते सति शास्त्रारम्भः क्रियते। अयोगव्यवच्छेदपादानुसारेण तत्र ब्रह्मणः जगत्कारणत्वं न सम्भवति, प्रधानस्यैव जगत्कारणत्वात्। अतः अयोगव्यवच्छेदः जगत्कारणत्व असम्भवे पर्यवस्यते। ब्रह्मणः जगत्कारणत्वं न सम्भवति, प्रधानस्य अचेतनस्यैव जगत्कारणत्वात् प्रधानविलक्षणं ब्रह्म नास्ति इति पूर्वपक्षः अत्र भवति। अत्र तु सद्विद्यावाक्यं विषयः, यद्यपि जगत्कारणप्रतिपादकानि उपनिषत्सु बहूनि वाक्यानि वर्तन्ते, अथापि सद्विद्यावाक्यं कुतः गृहीतमिति चेत् इदं तु वाक्यं साङ्ख्योक्तरीत्या अचेतनस्य जगत्कारणत्वं प्रतिपादयति एव प्रतीयते। अतः अचेतनस्य प्रत्यक्षसिद्धत्वात् प्रथमं बुद्ध्यारोहः भवति इति कृत्वा अचेतनकारणत्वं प्रथमतः निराक्रियते। अपि च इतरोपनिषद्वाक्यापेक्षया सद्विद्याप्रकरणस्य उपकर्मादि षड्विधतात्पर्यलिङ्गोपेतत्वात् कारणवाक्येषु इदं प्रधानं भवति इति कृत्वा प्रधानभूतस्य अस्य वाक्यस्य विचारः आवश्यकः इति इयं विद्या अत्र विषयत्वेन गृहीता इति स्थितिः। तत्र विषयवाक्यं तावत् सदैव सोऽन्येदमग्रासीत् एकमेवाद्वितीयं तदैश्वरबहुष्टां प्रचारयेति तत्तेजोषितः इत्यादि वर्तते। अत्र इदम् इत्यनेन प्रत्यक्षादिप्रमाणसिद्धं जगत् अग्रे सृष्टेः प्राक्काले सदैव आसीत् इत्यनेन परिदृश्यमानस्य प्रपञ्चस्य सत्तादात्म्यम् अवगम्यते। सदैव इत्यनेन सत्तादात्म्यम् अवगम्यते। अतः अत्र जगदभिन्नं किञ्चित् वस्तु सत्शब्देन उच्यते, तदेव च तदैक्षदुच्चां प्रजायेया इत्यादिना जगत्कारणत्वेन वक्ष्यते। तस्मात् जगदभिन्नमेव सच्छब्दार्थः भवितुमर्हति। अत्र जगदभिन्नं किम् इति पर्यालोचने कृते जगतः अचेतनत्वात् सत्वरजस्तमोरूप गुणमयत्वात् अस्य कारणभूतं यद्वस्तु तदपि अचेतनं सत्वरजस्तमो गुणगमेव भवितुमर्हति इति साङ्ख्यानां मर्यादा वर्तते। तदनुसारेण अत्र अचेतनभूतं प्रधानमेव सत्शब्देन उच्यते, तदेव जगत्कारणम् इति शङ्का जायते। किञ्च अत्र प्रकरणे एकविज्ञानेन सर्वविज्ञानप्रतिज्ञा आदौ वर्तते। तादृशप्रतिज्ञा उपपादनार्थम् इमानि वाक्यानि प्रवर्तन्ते।
ಅತ್ರ ಸದ್ವಿಜ್ಞಾನೇನ ಸರ್ವಸ್ಯ ಪ್ರಪಂಚಸ್ಯ ಜ್ಞಾನಮುಕ್ತಂ ಕದಾ ಭವಿತುಮರ್ಹತಿ ಸತ್ಶಬ್ದವಾಕ್ಯಸ್ಯ ಪ್ರಪಂಚಸ್ಯ ಚ ಐಕ್ಯಂ ಯದಿ ಭವೇತ್ ತದಾनीमेव ಸದ್ವಿಜ್ಞಾನೇನ ಪ್ರಪಂಚವಿಜ್ಞಾನಂ ಭವಿತುಮರ್ಹತಿ. ಅತಃ ಅನಯಾ ಪ್ರತಿಜ್ಞೆಯಾ ಚ ಕಾರ್ಯಕಾರಣಯೋಃ ಐಕ್ಯಮವಗಮ್ಯತೆ. ಪ್ರತಿಜ್ಞಾನಗುಣಂ ಯः ದೃಷ್ಟಾन्तಃ ಯಥಾ ಸೌಮ್ಯೇನ ಏಕೇನ ಮೃತ್ಯುಂಜಯಃ ಸರ್ವಂ ಬ್ರಹ್ಮಯಂ ವಿಜ್ಞಾಪನ ಸ್ಯಾತ್ ಇತಿ ಯः ದೃಷ್ಟಾन्तಃ त्रीणि त्रयो दृष्टान्ताः तत्र प्रदर्शिताः तत्रापि कार्यकारणयोः अनन्यत्वम् अवगम्यते. अतः प्रपञ्चस्य कारणभूतं यद्वस्तु तत् प्रपञ्चस्वरूपम् अचेतनं प्रधानमेव भवितुमर्हति इति पूर्वपक्षः जायते. किञ्च अत्र प्रतिज्ञादृष्टान्तस्य वर्तते. प्रतिज्ञातदृष्टान्तस्य प्रायः अनुमाने एव भवति. तेन अनुमानस्य अत्र प्रतिविज्ञा जायते. साङ्ख्योक्तस्य अनुमानस्य प्रतिविज्ञा जायते. अतः साङ्ख्यादि अनुमानेन साधयन्ति. अतः साङ्ख्यमतप्रतिविज्ञादि अत्र वर्तते प्रतिज्ञादृष्टान्तानुसारात्. अतः अचेतनकार्यानुगुणं सत्सद्वाक्यं कारणमपि अचेतनं प्रधानमेव भवितुमर्हति इति पूर्वपक्षः. अत्र च अनुमानमेवं विवक्षितं. प्रतिज्ञादृष्टान्ताभ्यां श्रुत्युक्ताभ्याम् उन्नीयमानम् अनुमानम् एवं भवति. इदं सत् अति पक्षः. सत्शब्दवाक्यम् अचेतनम् अचेतनप्रपञ्चाभिन्नत्वात् एवं सत्शब्दवाक्यम् अचेतनम् कुतः अचेतन प्रपञ्चज्ञातता प्रयोजकज्ञाततावत्वात्. एकविज्ञाने सर्वविज्ञानं किल यदा घटज्ञानेन मृत्युण्डः ज्ञातो भवति. अतः घटस्य ज्ञातताप्रयोजक ज्ञाततावत्वं मृत्युण्डस्य यथा वर्तते तथा सत्पदार्थज्ञानेन प्रपञ्चस्य ज्ञानं भवति इत्युक्त्या प्रपञ्चनिष्ठज्ञातताप्रयोजक ज्ञातता वक्तुमस्ति इति कृत्वा अत्र सत्शब्दवाक्यम् अचेतनमेव. तत्र प्रपञ्चनिष्ठ ज्ञातताप्रयोजक ज्ञाततावत्वमात्रात् प्रपञ्चाभिन्नत्वं कथं सिद्ध्यति इति चेत् यदि अनयोः अभेदः न स्यात् तर्हि कथं वा सद्विज्ञानेन प्रपञ्चः ज्ञायेत. तस्मात् प्रपञ्चनिष्ठज्ञातताप्रयोजक ज्ञाततावत्वेनैव ऐक्यं सिद्ध्यति. तादृश ऐक्यबलात् अचेतनं प्रधानमेव जगत्कारणम् इति पूर्वपक्षः. तस्मिन् पूर्वपक्षे सूत्रकारः वदति ईक्षतेर्नाशब्दम् इति. अत्र प्रातरेव भूयां विचारः जातः. अत्र किं वर्तते पक्षसाध्यहेतवः अत्र सूत्रकाराः अभिमुखाः भवन्ति. अत्र अस्मिन् मतानुसारेण नाशब्दम् इति साध्यवाचकं पदम् न अशब्दम् इति. सत् इति अध्याहरणीयं भवति. तदेव भाष्यादिग्रन्थेभ्यः अवगम्यते. अत्र अशब्दमिति शब्दस्य आनुमानिकं प्रधानमित्यर्थः. अत्र भाष्यकारेण एवं विग्रहः कृतः यस्मिन् शब्दे मया तु तद्विवरणं क्रियते अनन्तरं शङ्का आगच्छति. अशब्दम् इत्यस्य यस्मिन् शब्द एव प्रमाणं न भवति तत् अशब्दम् आनुमानिकं प्रमाणमित्यर्थः इति लिखितम्. अत्र प्रधानम् इति अर्थः कथं लभ्यते इत्युक्ते प्रधाने तावत् अनुमानं प्रमाणमिति साङ्ख्याः वदन्ति. शब्दस्य प्रामाण्यं नाङ्गीकुर्वन्ति प्रधाने. अतः यस्मिन् शब्द एव प्रमाणं न भवति किन्तु अनुमानमपि प्रमाणं भवति तत् अशब्दम् आनुमानिकं प्रधानम् इति अर्थः. एवञ्च अशब्दशब्दः प्रधानपरः न प्रधानं प्रधानभिन्नं सत्शब्दवाक्यं प्रधानभिन्नं कुतः ईक्षते
सच्छब्दवाच्य वाच्य अन्वय ईक्षणप्रतिपादय धातुसद्भावादे इति अत्र ईक्षतेः इति यदि शब्दपरः धातुपरः इष्टिभो धातुनिर्देशे इति वाचमानुसारात् अथापि अत्र पक्षनिष्ठत्वसम्पादनाय ईक्षते शब्दवाच्यम् ईक्षणं गृह्यते तथा च सच्छब्दवाच्यं प्रधानं न ईक्षणवत्वादित्यनुमानम् तर्हि कुतः ईक्षितेः इति कुतो नोक्तम् किमर्थम् ईक्षतेः इति उक्त्वा तदर्थस्य हेतुकरणं किमर्थमिति शङ्का जायते तत्रैव मत्वयम् सच्छब्दवाच्यं न प्रधानम् ईक्षणवत्वादित्युक्ते ईक्षणवत्वरूप हेतुः कथं सिद्ध्यति इति शङ्का भवति तादृश हेतुसिद्ध्यर्थम् ईक्षणवत्वरूप हेतुः श्रुतिश्च एतावता पूर्वपक्षः उक्तः सिद्धान्तः अत्र सच्छब्दवाक्यं प्रधानभिन्नम् ईक्षणवत्वादिति वक्तव्ये ईक्षते हि धातुनिर्देशः कुतः कृतः इति चेत् ईक्षणरूपहेतुसद्भावे किं प्रमाणमिति शङ्कायां हेतुग्राहक श्रुतिरूपप्रमाणसूचनार्थम् ईक्षते धातुनिर्देशः कृतः एवञ्च सच्छब्दवाक्यं न प्रधानम् ईक्षणवत्वादे प्रधाने तत्र ईक्षणवत्वं तु प्रधाने नास्ति इति कृत्वा प्रधानभिन्नमेव सच्छब्दवाक्यम् इति लभ्यते इतः परं का शङ्का भवेत् सूत्रकारः उपरितमेषु बहुषु सूत्रेषु यत्र यत्र प्रधानं निर्देशम् इच्छति तत्र सर्वत्र अनुमानपदं वा आनुमानिकपदं वा तत्र प्रयुङ्क्ते अत्र परम् अनुमानपदम् आनुमानिकपदं च परित्यज्य अशब्दम् इति शब्दं किमर्थं प्रधाननिर्देशार्थं प्रयुक्तवान् इति शङ्का जायते सूत्रकारशैली विरुद्धं भवति इति शङ्का भवति तत्र वदन्ति इयमेका शङ्का अनन्तरं यस्मिन् शब्द एव प्रमाणं न भवति इति भाष्यकारे विग्रहवाक्यम् उक्तं किल बहुव्रीहिसमाध्ये एवं विग्रहवाक्ये सति सामर्थ्यं कथं भवेत् समर्थः पदेति इति वर्तते समास अघटक पदसाधनक्षत्रे सामर्थ्यं न भवति इदानीम् एव प्रमाणम् इति शब्दद्वयं समास अघटकम् अतः समास अघटकपदसापेक्षत्वात् सामर्थ्यं न भवति सामर्थ्याभावे अशब्दमिति समासः कथं भवेत् इति काचन शङ्का समास अघटकपदनिरपेक्षत्वं सामर्थ्यं समास अघटकपदसापेक्षत्वे सामर्थ्यं नास्ति सामर्थ्याभावे समासोऽपि न स्यात् अतः भाष्यकारे किमर्थमेवं कृतम् इति शङ्का तत्र अभक्षः वायुभक्षः इतिवत् अपयेव भक्षयति इति अभक्षः इति महाभाष्यकारः प्रयुक्तवान् एवं वायुना भक्षयति इति वायुभक्षः तद्वत्र समासः गमकत्वात् समासो भवति इति ततः सत्यपि शब्दे प्रमाणं न भवति इति किल उच्यते तेन किं ज्ञायते शब्दः अनुमानं स्वयं प्रमाणं भवति इति ज्ञायते प्रधानसिद्धाय अनुमानोऽपि प्रमाणं भवति शब्दोऽपि प्रमाणं भवति शब्द एव प्रमाणं न भवति शब्द एव प्रमाणम् इत्युक्ते शब्दातिरिक्त प्रमाणशून्यत्वे सति शब्दप्रमाणकत्वं किल इदानीं शब्दातिरिक्तप्रमाणम् अनुमानं वर्तते तच्छून्यत्वमपि न भवति इति काचन शङ्का जायते तत्र भाष्याणाम् एवम् आशयः अत्र एवकारः न अवधारणार्थकः किन्तु खात्म्यार्थकः कृष्णः शब्दः प्रमाणं न भवति प्रधाने कुतः इत्युक्ते अनुमानसिद्धत्वादे प्रमाणस्य अप्राप्तेषार्थमर्थवति इति न्यायात् वैदिकः सर्वोऽपि शब्दः प्रधाने प्रमाणं न भवति इत्यभिप्रायेण शब्द एव प्रमाणं न भवति इति कात्म्यार्थकतया उक्तम् इति एको निर्वाहः अन्यः निर्वाहः अत्र प्रधानम् इति वा अनुमानम् इति शब्दं वा उपेक्ष्य प्रधान
प्रतिपादनार्थम् अशब्दशब्दः किमर्थं प्रयुक्तः इति आलोचने अत्र न्यायभाष्ये तावत् प्रमाणानां सम्प्लवः भवति इति निरूपितम्। एकमेव वस्तु अनैकैः प्रमाणैः ज्ञातुं शक्यते। यथा वह्निः प्रत्यक्षेणापि ज्ञायते अनुमानेनापि ज्ञायते, अतः प्रमाणानां सम्प्लवो भवति। यदा तावत् द्वयोः प्रमाणयोः एकत्र प्रवृत्तिर्भवति तादृशस्थले एकं प्रमाणम् अन्यस्य अनुवादकम् इति वक्तुं शक्यते वा? इतरप्रमाणसिद्धमर्थः इदं बोधयति चेत् इदम् अनुवादरूपम् इति वक्तुं शक्यते वा इति शङ्का जायते। तत्र किमुक्तं व्याख्यातृभिः, यत्र द्वे प्रमाणे एकस्मिन् वस्तुनि प्रवर्तेते तादृशस्थले अन्यतरप्रमाणं स्वविषयं प्रमाणान्तरगोचरतया यदि न विषयीकरोति तर्हि तत् अनुवादरूपं न भवति इति। इदानीं प्रत्यक्षेण वह्निर्दृश्यते अनुमानेन दृश्यते। प्रत्यक्षेण वह्निज्ञापने प्रवर्तमानम् इन्द्रियं तावत् न अनुमानसिद्धतया प्रदर्शयति। एवम् अनुमानेन यदा वह्निः ज्ञायते तदानीमपि तत् प्रत्यक्षसिद्धतया न प्रदर्शयति। एवञ्च प्रवर्तमाने द्वे प्रमाणे एकस्मिन् विषये यदि प्रत्येकं स्वं विषयम् इतरप्रमाणसिद्धतया न प्रदर्श्यते तदानीम् अनुवादरूपता नास्ति इति नैयायिकग्रन्थेषु निरूपितमस्ति। तद्वत् प्रकृतया आगच्छामः। इदानीं शब्दमात्रप्रमाणकं प्रधानमिति उक्तम्। एवं वक्तुः स्वप्रकारस्थो अभिप्रायः इति चेत् पूर्वपक्षयुक्तिः अत्र सूचनीया। प्रधानमेव जगत्कारणमिति अत्र युक्तिः सूचनीया। तदर्थम् एवं प्रयोगः कृतः। यत्र द्वे प्रमाणे प्रसरतः तत्र तावत् अन्यतरप्रमाणं प्रमाणान्तरगोचरतया स्वविषयम् अवगमयित्वेत् तत् स्वतन्त्रं प्रमाणं न भवति। यदा श्रुतिस्मृत्योर्विषये स्वीक्रियते, श्रुतिः यमर्थं प्रतिपादयति तमेव अर्थं स्मृतिरपि प्रतिपादयति। तत्र स्मृतिः स्वगोचरमर्थं श्रुतिविषयतया एव प्रतिपादयति। एवञ्च द्वयोः प्रमाणयोः प्रवृत्तिस्थले अन्यतरप्रमाणं स्वविषयं प्रमाणान्तरगोचरतया विषयीकरोति चेत् तत् परतन्त्रम्। प्रमाणान्तरगोचरतया न विषयीकरोति चेत् तत् स्वतन्त्रम् इति श्रुतिस्मृत्योर्विषये दृष्टम्। अनेन न्यायेन प्रधानं वर्तते। प्रधानं तावत् यदा श्रुत्यादि प्रतिपाद्यते अनुमानेनादि प्रतिपाद्यते तादृशस्थले या इदानीमेव सद्विद्याश्रुतिरेव स्वीक्रियताम्। इयं श्रुतिः प्रधानं यदा प्रतिपादयति तदा प्रतिज्ञादिष्टान्तयोः अत्र प्रदर्शितत्वात् अनुमानरूपता प्रतीयते इति कृत्वा स्वविषयं प्रधानम् अनुमानगोचरतया प्रदर्शयति। अतः अनुमानगोचरतया प्रदर्शितत्वात् अत्र शब्दः स्वतन्त्रं प्रमाणं न भवति, किन्तु अनुमानमेव स्वतन्त्रं प्रधानम् इति कृत्वा अत्र अनुमानेनैव इदं प्रधानं साधयितुं शक्यते, न तु शब्देन साधयितुं शक्यते इति अभिप्रायेण अत्र शब्दमात्रगोचरमिति व्याख्यानं कृतमस्ति कैश्चिन्महद्भिः। एवञ्च पूर्वपक्षयुक्तिसूचनार्थम् अत्र यतः इत्युक्ते द्वयोः प्रमाणयोर्मध्ये अत्र अनुमानं श्रुतिसिद्धमर्थं कथयति वा, श्रुतिः अनुमानसिद्धमर्थं कथयति वा इति विचारे प्रवर्तमाने इयं श्रुतिः अनुमानसिद्धम् अर्थमेव प्रदर्शयति इति कृत्वा अत्र श्रुतेः स्वातन्त्र्यं नास्ति, अनुमानस्यैव स्वातन्त्र्यं वर्तते इति आनुमानिकं प्रधानमेव प्रतिपादयितुं शक्यते इति पूर्वपक्षे इत्यसूचनाय अशुद्धपदप्रयोगः कृतः। एवञ्च यत् शब्दैकप्रमाणकं न भवति तत् अनुमानम् अत्र अशब्दशब्देन विवक्षित्वा
तद्भेदः सत्शब्दवाच्ये साध्यते इति एकः पक्षः। परन्तु अत्र काचन शङ्का भवति। उपरितनेषु अधिकरणेषु आनन्दमयोध्यासात् अन्तःसद्धर्मोपदेशात् आकाशतल्लिङ्गात् अत एव प्राणः उपरितनेषु सर्वेषु सूत्रेषु पक्षवाचकशब्दः प्रयुक्तो वर्तते। आनन्दमयः न जीवः एवं वर्तते। एवञ्च अस्मिन् सूत्रे परं पक्षवाचकशब्दः कुतो न प्रयुक्तः इति शङ्का सूत्रकारशैली विरुद्धतया वर्तते। आरम्भसूत्रे एवं किमर्थं कृतम् इति शङ्का जायते। तत्र एवम् अभिप्रायः प्रतीयते। अत्र अध्याहारः वक्तव्यः इति तद् समाधानान्तरं किमपि न भवति। तादृशस्थले अध्याहारः कर्तुं शक्यते। अत्र सते इति श्रुतौ विद्यमानः शब्दः सत्शब्दः। उपरितन अधिकरणेष्वपि श्रुतौ विद्यमानः शब्देव पक्षवाचकतया निर्दिष्टो वर्तते। अतः श्रुतौ विद्यमानः सत्शब्दः अत्र कुतः न प्रयुक्तः इति शङ्का तु बलवती वर्तते एव। तदर्थं तत्र व्याख्याताः तत्त्वमार्गानुसारः दृश्यते। कृष्णादि भवान् उपादेशे वा अत्र एकं समाधानमुच्यते। अशब्दमिति किमर्थः प्रयुक्तं सत्शब्दः कुतो न प्रयुक्तः इत्युक्ते अत्र सत्शब्दः पूर्वाधिकरणे सर्वेषां वेदान्तवाक्यानां ब्रह्मणि समन्वयः कृतः किल। ब्रह्मणि समन्वयः भवति प्रधानमेव प्रतिपाद्यते इति पूर्वपक्षः वर्तते। पूर्वपक्ष युक्तिसूचनार्थं प्रधानवाचकशब्दः अवश्यं प्रयोक्तव्यो भवति। अतः अशब्दमिति शब्दः प्रयुक्तः। किञ्च इदं भवता प्रातः यदुक्तं यथा वा सद्विद्यावाक्यं अस्मिन् वाक्ये षड्विधतात्पर्यलिङ्गोपेते प्रधानतमे अस्मिन् वाक्ये प्रधानं कारणमिति निश्चीयते तर्हि एतमनुलाभेन सर्वाण्यपि वाक्यानि वेदान्तवाक्यानि प्रधानकाराण्येव इति प्रबलः आक्षेपो भवति पूर्वपक्षिणां सोऽपि अभिप्रेतः। अतः तत् इति शब्दः यदि प्रयुज्येत तर्हि इतरवाक्यानां प्रधानपरत्वं नास्ति इति कदाचित् मन्येत। अतः सर्वेषामपि वाक्यानां प्रधानपरत्वं मत्वा यतः अयं पूर्वपक्षं करोति अतः अत्र सत् इति शब्दः न प्रयुक्तः इति एकं समाधानं भवितुमर्हति। अन्यत् समाधानम् अशब्दम् इति शब्देव पक्षपरः भवति। अशब्दम् आनुमानिकम् आनुमानिकम् अर्थः वर्णितः। अशब्दं न आनुमानिकं न सत्शब्दवाक्यम्। अत्र तु साध्येव अध्यार्तुं शक्यते। कुतः उपरितनेषु सूत्रेषु भेदवेदः अन्यः इति वर्तते। प्रतियोगिवादे पदं जीवादिति अध्याश्रियते। तद्वत् अशब्दम् आनुमानिकं प्रधानं न नाम सत्शब्दवाक्यं न भवति। कुतः हेतुः तदानीम् ईक्षतेः इति वक्तव्यम्। तत्र प्रातरपि विचारः आगतः। आनुमानिकप्रधानं यदि पक्षः भवति तर्हि ईक्षतेः इति कथमन्वेति इति। अत्र ईक्षितृत्व अभावादिति वक्तव्यम्। सत्शब्दवाच्यसम्बन्धितया श्रुतं यत् ईक्षणम् ईक्षितृत्वं तदभावात् प्रधानं न भवति इति वक्तव्यम्। तत्र ईक्षितृत्व अभावादिति वक्तव्ये ईक्षते इति कथं युज्यते इति प्रश्नः आगतः। तत्र एवं वक्तव्यम् इदं तु तर्करूपमिति चिन्त्यतां भवद्भिः। इदानीं प्रतिज्ञा क्रियते। प्रतिज्ञानिर्वाहार्थं तत्र अनुमानविषयः हेतुरपि प्रयोक्तुं शक्यते तर्कोपि वक्तुं शक्यते। इदानीं प्रधानं सत्शब्दवाच्यं न भवति। तत्र तर्कः यदि प्रधानं सत्शब्दवाच्यं भवेत् तर्हि सत्शब्दवाच्यसम्बन्धितया श्रूयमाणम् ईक्षणमपि भवेत् इति प्रसञ्जनम्। ईक्षतेः इति ईक्षतेः प्रसक्तेः इत्यर्थः। ईक्षणं भवेत्। यतः ईक्षणं नास्ति तत्र तस्मात् प्रधानं सत्शब्दवाक्यं न इति तर्कप्रदर्शकतयापि
समर्थनं कर्तुं शक्यते इति प्रतिभाति इदन्तु भाष्ये व्याख्यातारः सच्छब्दवाक्यं न प्रधानमित्येव कृतवन्तः भाष्यकारैः ब्रह्मसूत्राणां त्रीणि व्याख्यानानि कृतानि दीपः सारः श्रीभाष्यमिति त्रीणि व्याख्यानानि वर्तन्ते भाष्यकारे वर्तते तत्र सारः संक्षिप्तः मुद्रितानि ब्रह्मसूत्रव्याख्या अतिसंक्षिप्तः वेदान्तसारः इति तदरेत्या किञ्चित् विस्तृतः वेदान्तदीपः श्रीभाष्यं तु अतिविस्तृतं वर्तते तत्र वेदान्तसारे वर्तते अशब्दम् आनुमानिकं प्रधानं तत् वेदान्तवेद्यं न अत्र प्रधानमेव पक्षः ज्ञायते कुतः ईक्षते सदैव सौम्येदमचरासेत् एकमेवाद्वितीयमिति प्रस्तुतजगत्कारणव्यापारवादिना ईक्षते धातोः श्रवणात् इति एवं वेदान्तदीपे अशब्दम् आनुमानिकम् अचेतनं न जगत्कारणम् सदैव सौम्येदमिति जगत्कारणतया प्रतिपादितान्वेनः ईक्षणव्यापारात् इति वर्तते तस्मात् अशब्दमिति पक्षीकृत्य तत्र मया प्रधानभेदः सच्छब्दवाक्यभेदः आदयितुं शक्यते अयमपि एतेषां सम्मते एव इति प्रतीयते तदनन्तरं पूर्वपक्षस्य निरसनन्तरं भवति कुतः प्रधानं सच्छब्दवाक्यम् ईक्षणं नास्ति इति एकः हेतुः तदा पूर्वपक्षिणा उक्तं किल साधकतया एकविज्ञाने प्रतिज्ञा सर्वविज्ञानप्रतिज्ञा मृद्घटदृष्टान्तश्च कथं भवितुमर्हति कार्यकारणयोः ऐक्ये किल प्रतिज्ञानिरोधं शक्यते अतः कार्यस्य परिदृश्यमानस्य जगतः सच्छब्दवाक्यस्य प्रधानत्वाभावे तत्र एकविज्ञानेन प्रतिज्ञा वा मृद्घटदृष्टान्तो वा कथं सङ्गच्छेत इति शङ्का भवति तत्रोच्यते प्रधानकारणतावादिनां मतेति अत्र सदैव सौम्येदमिति अभेदं निर्देशः नोपपद्यते एकविज्ञानेन सर्वविज्ञानप्रतिज्ञातु नोपपद्यते अत्र इदं सर्वमित्यनेन चेतनाचेतनमिश्रं सर्वमपि जगद्दृश्यते न केवलम् अचेतनमात्रम् अतः चेतनमिश्रम् अचेतनम् अतः चेतनाचेतनमिश्रस्य सर्वस्य जगतः सतु इत्यनेन सच्छब्दवाक्येन ऐक्यमुपदिष्टमस्ति भवन्मचेत् अचेतनप्रपञ्चस्य ऐक्यं प्रधाने भवितुमर्हति चेतनप्रपञ्च ऐक्यं तु प्रधाने नैव भवितुमर्हति एवम् अचेतनप्रधानविज्ञानेन अचेतनस्थूलजगतः ज्ञानं भवितुमर्हति उपादानोपयेय ऐक्यात् चेतनस्य जीवस्य प्रधानस्य ऐक्याभावात् इदं शब्दनिर्दिष्ट सर्वजगदन्तर्गत चेतनविज्ञानं नैव उपपादितं भवति असम्मतेकमेव पश्चात् वक्ष्यामि इदानीं तु अत्र भाष्यकाराणाम् अभिप्रायः प्रधानम् अस्मिन् वाक्ये न प्रतिपाद्यते इत्येव अस्य अधिगमनस्य मुख्यः विषयः भवन्मते परम् एकविज्ञानेन सर्वविज्ञानं कथं भवति इत्यादिकं तु उपरिक्लेशाधिकरणे वक्ष्यते तदेव भाष्यकारे उल्लिखितं वस्तुविरोधस्तु विलक्षणत्वाधिकरणादिषु उपादयिष्यते इति उक्तम् अत्र केवलं प्रधानातिरिक्तं जगत् ब्रह्मकारणं न भवति ब्रह्मणः जगत्कारणत्वं न भवति इति एतन्मात्रं निरस्यते अत्र किञ्च इदम् अनुमानवेशमेव इदं वाक्यमिति उक्तं किल प्रतिज्ञा दृष्टान्तः उभाभ्याम् अनुमानं सूच्यते अतः आनुमानिकप्रधानस्य प्रतिज्ञा भवति इति यदुक्तं तत्र हेतुः अनुमानस्य जीवातुः हेतुः प्रतिज्ञादृष्टान्तमात्रेण न प्रसिद्ध्यते हेतुः अनुमानस्य मुख्यम् अतः अनुमानस्य जीवातुभूतायाः हेतुः सः अत्र वाक्ये न निर्दिष्टः हेतुस्थितः इत्युक्ते सत् अचेतनम् अचेतनप्रपञ्चे एकत्वादिति वा वक्तव्यम् अथवा प्रपञ्चः सदुपादानकः अचेतनोपादानकः कार्यत्वादि घटयते इति वा वक्तव्यम् अत्र हेतुनिर्देशः श्रुतौ नास्ति इति कृत्वा तत्र अनुमानस्य अत्र प्रतिविज्ञानः भवति अथ प्रतिज्ञादृष्टान्ताभ्यां हेतुरुन्नीयते प्रतिज्ञादृष्टान्तस्य अनुमानस्थले भवति अतः हेतुः उन्नीयते कार्यत्वादित्यादि हेतुः
उन्नीयते इति यदि सङ्केतः तर्हि उन्नयनं कदा भवेत् प्रतिज्ञादृष्टान्तो यदि अनुमाने एव भवतः तदानीं हेतुः उन्नेतुं शक्यते प्रतिज्ञादृष्टान्तो तु अनुमाने एव भवतः इति नास्ति निर्बन्धः तत्र तदेव सूक्ष्मतया भाष्यादिरुक्तं कदाचित् दृष्टान्तः प्रतिज्ञा क्रियते प्रतिज्ञानन्तरं दृष्टान्तः किमर्थं क्रियते इत्युक्ते अनुमानार्थं न या प्रतिज्ञा कृता सा न सम्भवति इति असम्भवशङ्का यदि भवेत् तादृश असम्भवशङ्कापरिहारार्थमपि दृष्टान्तः वक्तुं शक्यते इदानीम् एकविज्ञानेन सर्वविज्ञानं प्रतिज्ञातं कथं वा एकस्य विज्ञानेन सर्वं विज्ञातं भवेत् अतः इयं प्रतिज्ञा न सम्भवति इति असम्भवशङ्कायां सम्भवप्रदर्शनार्थं यथा सौम्य एकेन मृत्पिण्डेन सर्वं मन्मयं विज्ञातं स्यात् मृत्पिण्डेन एकेन ज्ञातेन तत्कार्यपूर्वं सकलं यथा विज्ञातं भवति तथा कार्यस्य ब्रह्मणः ज्ञानेन सर्वं कार्यं ज्ञातुं शक्यते इति असम्भवप्रदर्शनार्थत्वात् दृष्टान्तस्य प्रतिज्ञादृष्टान्तयोः अनुमानिकान्तत्वं नास्ति इति कृत्वा अत्र आनुमानिकस्य प्रधानस्य अत्र प्रतिविज्ञानं भवति अतः आनुमानिकप्रधानं जगत्कारणं न भवति तद्विलक्षणं ब्रह्म जगत्कारणम् एवञ्च प्रधानविलक्षणस्य जगत्कारणत्वं नास्ति इति यः असम्भवः तादृश असम्भवनिराकरणार्थमिदम् अधिकरणम् एवमेव उपरिजनान्यधिकरणान्यति इदानीं प्रधानविलक्षणत्वे साधिते सति चिदचिद्विलक्षणस्य ब्रह्मणः कारणत्वं वर्तते चिद्विलक्षणस्य ब्रह्मणः कारणत्वं न सम्भवति जीवस्यैव जगत्कारणत्वसम्भवादिति आशङ्कायाम् आनन्दमयादिकरणे तत्समाधानमुक्तम् तदुपरि विशिष्य सामान्यतः साधारणशब्दानां चिदचिद्विलक्षणब्रह्मपरत्वे द्वाभ्याम् अधिकरणाभ्यां निर्णीते सति अचेतन असाधारणशब्दैः चेतन असाधारणशब्दैश्च जगत्कारणत्वं यत्र निर्दिश्यते तादृशवाक्यान् निराहृत्य तेषां अचेतनविशेषाणां चेतनविशेषाणामेव जगत्कारणत्वं तद्विलक्षणस्य ब्रह्मणः कारणत्वं न सम्भवति शङ्कापरिहारः उपरितनाधिकरणे क्रियते अतः यथाचित्ते उपन्यासं तदुपरि ಇದುವರೆಗೆ ವಿಶಿಷ್ಟಾದ್ವೈತ ಸಿದ್ಧಾಂತದಂತೆ ಈಕ್ಷತ್ಯಧಿಕರಣದ ಮೊದಲನೆಯ ಸೂತ್ರದ ಅರ್ಥವನ್ನು ಪಂಡಿತ ರಾಮಾನುಜ ತಾತಾಚಾರ್ಯರು ನಮ್ಮ ಮುಂದೆ ಇಟ್ಟಿದ್ದಾರೆ. ಅದ್ವೈತ ಸಿದ್ಧಾಂತದಂತೆ ರಾಮಾನುಜ ಭಾಷ್ಯದಲ್ಲೂ ಕೂಡ ಈ ಅಧಿಕರಣದಲ್ಲಿ ಜಗತ್ಕಾರಣತ್ವವು ಬ್ರಹ್ಮನ ಲಕ್ಷಣ ಅಂತೇನು ಹಿಂದೆ ಹೇಳಲ್ಪಟ್ಟಿತ್ತು ಅದು ಅಸಂಭಾವಿತ, ಜಗತ್ಕಾರಣತ್ವ ಪ್ರಧಾನದಲ್ಲಿದೆ ಅನ್ನೋ ಆಕ್ಷೇಪ ಬಂದಾಗ ಅದಕ್ಕೆ ಪೂರ್ವಪಕ್ಷ ಯುಕ್ತಿ ಪ್ರತಿಜ್ಞಾ ದೃಷ್ಟಾಂತ ಮತ್ತು ಏಕವಿಜ್ಞಾನೇನ ಸರ್ವವಿಜ್ಞಾನ. ಈ ಸದ್ವಿದ್ಯೆಯಲ್ಲಿ ಸದೈವ ಸೌಮ್ಯ ಅನ್ನೋ ಪ್ರಕರಣದಲ್ಲಿ ಏಕವಿಜ್ಞಾನದಿಂದ ಸರ್ವ ಜಗತ್ತಿನ ವಿಜ್ಞಾನವನ್ನ ಹೇಳಲಾಗಿದೆ. ಇದನ್ನು ಸಮರ್ಥಿಸಬೇಕಾದರೆ ಆ ಜಗತ್ತಿಗೆ ಕಾರಣವಾದ ವಸ್ತು ಮತ್ತು ಜಗತ್ತು ಒಂದೇ ಆಗಿರಬೇಕು. ಕಾರ್ಯಕಾರಣಗಳಿಗೆ ಅಭೇದ ಇರೋದು ಉಪಾದಾನ ಕಾರಣ ಆದರೆ ಮಾತ್ರ ಮೃತ್ಪಿಂಡ ಘಟಗಳಿಗೆ ಬಂತು. ಅಚೇತನವಾದ ಪ್ರಧಾನವು ಜಗತ್ತಿಗೆ ಕಾರಣ ಅಂತ ಒಪ್ಪಿಕೊಂಡ್ರೆ ಆವಾಗ ಏಕವಿಜ್ಞಾನದಿಂದ ಪ್ರಧಾನ ವಿಜ್ಞಾನದಿಂದ ಜಗದ್ವಿಜ್ಞಾನವನ್ನು ಕೂಡಿಸಬಹುದು. ಹೀಗೆ ಈ ಯುಕ್ತಿಯಿಂದ ಸದ್ವಿದ್ಯೆಯಲ್ಲಿ ಸದೈವ ಸೌಮ್ಯ ಅನ್ನೋ ಪ್ರಕರಣದಲ್ಲಿ ಜಗತ್ಕಾರಣತ್ವವು ಪ್ರಧಾನಕ್ಕಿದೆ, ಬ್ರಹ್ಮನಿಗಿಲ್ಲ, ಅದನ್ನ ಬ್ರಹ್ಮದ ಲಕ್ಷಣ ಅಸಂಭಾವಿತ ಅಂತ ಬಂದಾಗ ಈಕ್ಷತೇಹ ನಾಶಬ್ದಂ ಅನ್ನೋ ಸೂತ್ರ ಇದಕ್ಕೆ ಪರಿಹಾರವನ್ನು ಹೇಳುತ್ತದೆ. ಇಲ್ಲಿ ನ ಅಶಬ್ದಂ ಅನ್ನೋದು ಸಾಧ್ಯವಾದ ಪದ, ಸತ್ ಎಂಬ ಪದವನ್ನು ಅಧ್ಯಾಹಾರ ಮಾಡಿಕೊಳ್ಳಬೇಕು. ತಾಟ ಸದ್ವಿದ್ಯಾ ಪ್ರಕರಣದಲ್ಲಿ ಹೇಳಲ್ಪಟ್ಟ ಸತ್ ನ ಅಶಬ್ದಂ ನ ಆನುಮಾನಿಕವಾದ ಪ್ರಧಾನ ಆಗುವುದು ಸಾಧ್ಯ ಇಲ್ಲ. ಯಾಕೆಂದ್ರೆ ಈಕ್ಷತೆ ಅಲ್ಲಿ ಜಗತ್ಕಾರಣವಾದ ವಸ್ತುವಿಗೆ ಜ್ಞಾನವನ್ನು ಹೇಳಲಾಗಿದೆ, ಪ್ರಧಾನ ಜಡ, ಆದ್ದರಿಂದ ಅದಕ್ಕೆ ಜ್ಞಾನ ಕೊಡೋದಿಲ್ಲ. ಹಾಗಾದರೆ ಬ್ರಹ್ಮನೇ ಕಾರಣ ಅಂತ ಇಲ್ಲಿ ಸತ್ಪದೆಯನ್ನು ನೀವು ಬ್ರಹ್ಮನನ್ನು ತೆಗೆದುಕೊಂಡ್ರೆ ಅದ ಪ್ರಧಾನಕ್ಕೆ ಹೇಳಿರುವ ಪೂರ್ವಪಕ್ಷ ಯುಕ್ತಿ ಏಕವಿಜ್ಞಾನೇನ ಸರ್ವವಿಜ್ಞಾನ ಕೂಡುತ್ತದೆ ಅಂತ. ಅದರ ತಪ್ಪು. ಸದೇವ ಸೌಮ್ಯ ಇದಮಗ್ರ ಆಸೀತ್, ಇದಂ ಸರ್ವಂ ಅಗ್ರೆ ಸದೇವ ಆಸೀತ್ ಅಂತಂದಾಗ ಇದಂ ಅನ್ನೋ ಪದದಿಂದ ಚೇತನ ಅಚೇತನ ಎರಡೂ ಸೇರ್ತದೆ. ಇಲ್ಲಿ ಚೇತನ ಪ್ರಪಂಚವು
ಪ್ರಧಾನಕ್ಕಿಂತ ಅಭಿನ್ನ ಆಗೋಕ್ಕೆ ಸಾಧ್ಯ ಇಲ್ಲ. ಅಲ್ಲ, ಪ್ರಧಾನ ಜ್ಞಾನದಿಂದ ಚೇತನಾಚೇತನ ಪ್ರಪಂಚದ ಜ್ಞಾನ ಬರಲಿಕ್ಕೆ ಸಾಧ್ಯ ಇಲ್ಲ. ಆದ್ದರಿಂದ ಏಕವಿಜ್ಞಾನಿನ ಸರ್ವವಿಜ್ಞಾನ ಪ್ರಧಾನ ಪಕ್ಷದಲ್ಲಿ ಕೂಡುವುದಿಲ್ಲ. ಬ್ರಹ್ಮನಲ್ಲಿ ಬ್ರಹ್ಮನ ಜಗತ್ತಿಗೆ ಉಪಾದಾನ ಕಾರಣನೂ ಆಗಿರೋದರಿಂದ ಬ್ರಹ್ಮವಿಜ್ಞಾನಿನ ಸರ್ವವಿಜ್ಞಾನ ಚೇತನಾಚೇತನಾತ್ಮಕ ಪ್ರಪಂಚ ವಿಜ್ಞಾನ ಕೊಡ್ತದೆ ಅಂತ ಈ ಪ್ರಕರಣದಲ್ಲಿ ಪ್ರತಿಪಾದ್ಯವಾದದ್ದು ಪ್ರಧಾನ ಅಲ್ಲ, ಬ್ರಹ್ಮನೇ. ಅದನ್ನು ಜಗತ್ಕಾರಣಸ್ಥ ಬ್ರಹ್ಮನಿಗೇ ಕೊಡ್ತದೆ ಎನ್ನುವುದು ಈಕ್ಷದೇಶ ನಾಶಬ್ರಹ್ಮನ ಸೂತ್ರದ ಅರ್ಥ. ಸತ್ ಅಶಬ್ದಂ ನ, ಅಶಬ್ದಂ ಅಂದರೆ ಪ್ರಧಾನಂ ನ ಈಕ್ಷತೆ ಅನ್ನೋದು ಸೂತ್ರ ಅರ್ಥ. ಇನ್ನು ಮುಂದೆ ದೇವನಾಥಾಚಾರ್ಯರು ದ್ವೈತ ಭಾಷ್ಯವು ಏನು ಈ ಸೂತ್ರಕ್ಕೆ ಅರ್ಥ ಹೇಳಿದೆಯೋ ಇದರ ಬಗ್ಗೆ ಕೆಲವು ಆಕ್ಷೇಪಗಳನ್ನು ತತ್ವಮಾರ್ತಾಂಡ ಗ್ರಂಥದಲ್ಲಿ ಮಾಡಲಾಗಿದೆ. ಆ ಆಕ್ಷೇಪಗಳನ್ನು ನೇರವಾಗಿ ನಮ್ಮ ಮುಂದೆ ಇಡ್ತಾರೆ. ಅದಕ್ಕೆ ಉತ್ತರವನ್ನ ಹಯವದನ ಪರಾಣಿಕರು ನಿರೂಪಣೆ ಮಾಡ್ತಾರೆ. ಆಮೇಲೆ ಚರ್ಚೆ ನಡೆಯುತ್ತದೆ. ದೇವನಾಥಾಚಾರ್ಯರು ನಿರೂಪಣೆ ಮಾಡಬೇಕು ಅಂತ ಅನ್ಕೊಂಡ್ರು. ಅರ್ಧ ಗಂಟೆ ಪೂಜ್ಯ ಶ್ರೀಚರಣಾನ್ ಪ್ರಣಮ್ಯ ಅಸ್ಮದ್ ಗುರುಚರಣಾನಾಂ ಸನ್ನಿಧೌ ಅಭಿವಂದನಾನಿ ನಿವೇದ್ಯ ಸರ್ವಾನ್ ವಿದುಷಃ ಅಭಿವಂದ್ಯ ಈಕ್ಷತ್ಯಧಿಕರಣೆ ಮಹ್ಯಂ ದತ್ತಃ ಅಂಶಃ ವರ್ತತೆ. ತತ್ವಮಾರ್ತಾಂಡರೀತ್ಯ ತತ್ರ ಪ್ರಥಮಸೂತ್ರಸ್ಯ ಅಕ್ಷರ ಆನುಗುಣ್ಯಾಭಾವಃ, ಅನಂತರಂ ತತ್ರ ಉಪಾಸನಾ ವಿಧಿಸ್ಥಲೆ ಸರ್ವಶಬ್ದವಾಚ್ಯತ್ವ ಸಿದ್ಧಾಂತಸ್ಯ ಭಂಗಃ ದ್ವೈತಮತೆ ಭವತಿ ಇತಿ ವಿಷಯದ್ವಯಂ ಉಪಪಾದನೀಯಮಿತಿ. ತತ್ರ 20 ನಿಮೇಷೇಷು ಕಾಂಶ್ಚಿತ್ ಅಂಶಾನ್ ಅಹಂ ನಿವೇದಯಾಮಿ. ಪ್ರಾತಃ ಸದೇವ ತತ್ರ ಈಕ್ಷತೇರ್ನಾಶಬ್ದಂ ಇತ್ಯತ್ರ ಸದೀಕ್ಷತೇಃ ಇತ್ಯೇವ ಕುತೋ ನ ಸೂತ್ರಿತಂ ಇತಿ ಪ್ರಶ್ನಃ ವಿಶೇಷೇಣ ವಿಚಾರಿತಃ. ತತ್ರ ತತ್ವಮಾರ್ತಾಂಡೆ ಬಹವಃ ಸಮಾಧಿಪ್ರಕಾರಾः ಪ್ರದರ್ಶಿತಾः, तथापि ते अत्र नोच्यन्ते मया, यतः विचारः भवति चेत् यतः दत्तः विषयः सः नास्ति. तत्र सूत्रार्थस्य प्रतिपादितस्य अनानुगुण्यम् इति यः अंशः तत्र केचित् काश्चिद्युक्तयः उच्यन्ते. तत्र प्रथमा युक्तिः उच्यते समन्वयाधिकरणपर्यन्तं ब्रह्मणः सर्वशब्दवाच्यत्वं सिद्धम्. ततः परम् इदानीं वाच्यत्वव्यतिरेकः न सन्देहः विषयः. एवं चेत् अत्र किमर्थं वाच्यत्वं साधनीयम् इति. तत्र शङ्केत औपनिषदस्य वस्तुनः वाच्यत्वं विना ईक्षणीयत्वं न सम्भवति. अतः ईक्षणीय अयम् एकः प्रश्नः पूर्वं गतः. अन्यः अंशः ईक्षणीयत्वम् इति द्वैतिभिः हेतूकृतम्. ईक्षतेः इति वर्तते. तत्र ईक्षणीयत्वम् इति शब्दात् न लब्धम्. लब्धम् चेदपि कथञ्चित् तत् कथं वाच्यत्वं साधयेत्. तत्र वक्तुं शक्यते औपनिषदस्य वस्तुनः वाच्यत्वं विना ईक्षणीयत्वं न भवति इति. अस्मत् सिद्धान्ते तावत् औपनिषदस्य वाच्यत्वं विनैव ईक्षणीयत्वम् उपपाद्यते. तत् अनन्तरम् उच्यते. इदानीं दोषकथनमेव तैः उक्तम्. कथमिति चेत् अत्र प्रकृते अधिकरणे विषयवाक्यम् एतस्मात् जीवघनात् परात्परम् पुदिशयम् पुरुषम् ईक्षते इति वाक्यम् द्वैतसिद्धान्ते. परन्तु ततः प्राक् यस्तेतमेकम् एतम् ओङ्कारे त्रिमात्रेण ओङ्कारेण अभिध्यायीत इति अस्ति. तत्र त्रिमात्रेण ओङ्कारेण अभिध्यानम् पूर्वोक्तम्, अनन्तरम् ईक्षणम् उक्तम्. एवञ्च ध्यानेक्षणयोः
हेतुसाध्यभावो लब्ध यः हेतुसाध्यभावः समानकर्तृकत्वञ्च लब्धे एवञ्च ध्यानं प्रथमम् अनन्तरं वीक्षणम् तत्र उच्यमानं वीक्षणं ध्यानफलभूतं कथं वाच्यत्वपर्यवसायि स्यात् इति प्रश्नः तत्र उच्यते तत्र ध्यानं तावत् श्रवणसाध्यं मननसाध्यं मननं च श्रवणसाध्यं एवञ्च श्रवणं तावत् वाच्यत्वं विना न सम्भवति इति हेतोः यदि अत्र ईक्षणीयत्वशब्देन ईक्षणशब्देन वाच्यत्वम् उच्यते वाच्यत्व अविनाभावः लभ्यते इति कथ्यते तदपि न यतः श्रोतव्यो मन्तव्यो निदिध्यासितव्यः अनन्तरम् आत्मनि खलु हरे दृष्टे श्रुते मते इत्यादौ श्रवणस्य दर्शनस्य पृथक् प्रतिपादनम् अस्ति तर्हि भवतां सिद्धान्ते कथम् इति चेत् अस्माकं सिद्धान्ते दर्शनं न विधीयते दर्शनं तावत् स्वतः अविधेयम् प्रमाणवस्तुपरतन्त्रं दर्शनं विधेयमिति नोच्यते ध्यानं तावत् मोक्षसाधनमपि नास्ति दर्शनसमान आकारतापन्नं ध्यानं विधीयते तत् कथं विधीयते इति चेत् द्रष्टव्यो मन्तव्यः इति सव्यप्रत्ययद्वयश्रवणेऽपि आदिशेयं वृणीते त्रीन् वृणीते इतिवत् अनन्तरम् अन्यत्रापि अर्धम् अन्तर्वेदि अर्धं बहिर्वेदि इत्यादिवत् विशिष्टविधानं तत्र प्रत्ययद्वयश्रवणेऽपि स्वीक्रियते अत्र मीमांसाविचारः अत्र न क्रियते एवमेव अग्ने पथिकते पुरोडाशमष्टाकपालम् इत्यत्र विभक्तिद्वयश्रवणेऽपि पथिकृते अग्नये इति चतुर्थीद्वयश्रवणेऽपि पथिकृत्वविशिष्टाग्निः उद्देश्यतया स्वीक्रियते यथा तद्वत् इदमपि उपपद्यते इति अस्माकं रीतिः एवञ्च ईक्षणीयत्वं तावत् परात्परं पुरुषयं पुरुषं वीक्षते इत्यत्र उच्यमानं वीक्षणं तावत् दर्शनसमानाकारं वीक्षणं वा तत् फलभूतं वीक्षणं वा वक्तव्यं तदपेक्षया तत् कथं वाच्यत्वं साधयेत् इति न हि ईक्षणीयस्य वाच्यत्वम् असाधारणो धर्मः इत्यत्र कथितमस्ति अनन्तरं यदि कथञ्चित् वाच्यत्वमेव अत्र हेतु क्रियते ईक्षणीयत्वमित्यनेन श्रवणविषयत्वमेव यदि हेतु क्रियते तर्हि सूत्रे एवं स्यात् श्रुतेः श्रुतत्वात् तर्हि श्रुतत्वादिति स्थितेश्चेत् अन्तिमसूत्रं तावत् व्यर्थं स्यात् पौनरुक्त्यं स्यात् श्रुतेः इत्येव स्यात् ब्रह्म निर्गुणं ब्रह्म चन्द्रिकायां सम्यक् उपवादितं निर्गुणं ब्रह्म सगुणं ब्रह्म इति मया बहु क्लेशः अनुभूतः निर्गुणं ब्रह्म सगुणं ब्रह्म इति द्वैतीनां सिद्धान्ते नास्ति किल इति अनन्तरं कथञ्चित् ज्ञातं प्राकृतगुणरहितं ब्रह्म निर्गुणं ब्रह्म जीवभिन्नं तत्त्वं निर्गुणं ब्रह्मेत्युच्यते इति जनतं ज्ञातं तदेव किल तत्र निर्गुणं ब्रह्म वाच्यं श्रुतेः इत्येव वक्तुं शक्यते किल वाच्यत्वेन श्रुतेः शतशः श्रुतयः सन्ति तत्र द्वैतिभिरेव उपात्ताः श्रुतयः तत्र मया द्वैतखण्डनार्थं नागतं मम दत्त्वविषयः अनुदामि तत्र शतशः अथ कस्मादुच्यते परं ब्रह्म तस्मादुच्यते परं ब्रह्म इति उच्यते कथं कस्मादुच्यते ब्रह्मेति तस्मादुच्यते परं ब्रह्म इति अत्र इदं वाक्यं नोक्तं बृहत् ब्रह्म तस्मादुच्यते अन्यत् वाक्यं तत्र उच्यते परं ब्रह्मेति इति वाक्यम् अत्र उपात्तमस्ति बृहन्तोषस्मिन् गुणः इति वाक्यम् अत्र नोपात्तम् आचार्यः तद्वाक्यं तस्यैव एवञ्च उच्यते ब्रह्म इति साक्षात् ब्रह्मणः वाच्यत्व वचनानि बहूनि सन्ति तर्हि किमर्थं तत्र ईक्षणपदस्य ईक्षतेः इति निर्देशः तत्र तावत् अर्थपर्यन्तं स्वीकरणम् अनन्तरं तावत् ईक्षणीयत्वपर्यन्तं तत्र निर्वाहः एतादृशक्लेशः किमर्थं कर्तव्यः इति अनन्तरम् एका आपत्तिः उक्ता अस्ति
तत्र निर्गुणं ब्रह्म अत्र पूर्वं न पक्षीकृतं गौणश्चेत् नात्मशब्दादित्यत्र तत्र निर्गुणब्रह्मणः कथं तत्र उपस्थितिः भवति किञ्च अत्र श्रुतिवाक्यं भवति परात्परं पुरुषयं पुरुषमीक्षते इति गौणश्चेत् नात्मशब्दादित्यत्र आत्मनेव आत्मानं पश्येदिति श्रुतिः उपात्ता अत्र वर्तमान पुरुषशब्दं त्यक्त्वा पुरुषशब्दस्तु भगवदसाधारणशब्दः भगवदसाधारणं शब्दं त्यक्त्वा पूर्वमेवाविघातमिति तत्पुरुषस्य पुरुषत्वं बृहदारण्यकेऽपि सयत्पूर्वस्मान् सर्वान् पात्मन औषधि इति पुरुषशब्दार्थ बहुत्र पुरुषशब्दः परब्रह्मपरः विष्णुपरः तर्हि पुरुषशब्दे असाधारणे श्रूयमाणे सति तं शब्दं त्यक्त्वा श्रुत्यन्तरं किमर्थं तत्र विषयवाक्यत्वेन अन्यस्मिन् सूत्रे स्वीक्रियते अस्तु स्वीक्रियते स्वीकरणेन को लाभः अनन्तरसूत्रद्वयेन श्रुत्यन्तरद्वयं स्वीकृत्य शङ्कानिवारणं कृतं व्यधिकरणासिद्धिनिवारणार्थं वाच्यत्वव्यधिकरणं तत्र इदम् ईक्षणीयत्वम् इति प्रश्ने सति व्यधिकरणत्वाद् असिद्धिः व्यधिकरणासिद्धिः तत्र इमाम् असिद्धिं निराकर्तुं गौणश्चेत् नात्मशब्दात् तदुपरि सूत्रद्वयं गौणश्चेत् नात्मशब्दात् सन्निष्ठस्य मोक्षोपदेशात् प्रतिज्ञाविरोधाय सूत्रं नास्ति हेयत्वावचनाच्चे सूत्रद्वयेन तावत् तत्र आत्मशब्दस्तु साधारणः जीवेपि भवितुमर्हति इति कृत्वा तत्र सूत्रद्वयम् उपात्तमस्ति तदपि सूत्रद्वयं विषयद्वयेन योजितमस्ति यस्यानुवित्त प्रतिबुद्ध आत्मा इति तत्र श्रुत्यन्तरं तृतीयसूत्रे चतुर्थसूत्रे तावत् तमेवैकं विजानथ आत्मा अन्यावाचः विमुञ्चथ अमृतस्तेज सेतुः इति वाक्यं तत्र स्वीकृतमस्ति इदानीमयं प्रश्नः वर्तते एकस्य उपनिषद्वाक्यस्य स्वीकारेण सर्वस्य उपपत्तौ इदं कथम् एवं कृतमिति किं तत् उपनिषद्वाक्यम् इति चेत् तमेवैकम् आत्मानं जानथ आत्मानम् अन्यावाचो विमुञ्चत इत्येव सर्वत्र वक्तुं शक्यते जानथ इत्यनेन ईक्षतेः आगच्छति गौणश्चेत् नात्मशब्दः इति आत्मशब्दः तत्र वर्तते हेयत्वावचनाच्च एतत् तन्निष्ठस्य आत्मनिष्ठस्य मोक्षोपदेशः तत्रापि तमेवैकं जानथ इति उपादितमस्ति एवं चेत् तदेव तदेव एकं वाक्यं स्वीकृत्य सर्वोपत्तौ एकैकसूत्रस्य बहूनि विषयवाक्यानि किमर्थं पृथक् पृथक् विषयवाक्यानि किमर्थं स्वीकृतानि इति अनन्तरं कश्चित् प्रश्नः कृतः तत्र व्यासतीर्थैः एवम् उक्तमस्ति व्यासतीर्थेन उक्तम् अत्र अन्यः प्रश्नः कृतः तत्र पूर्वपक्षयुक्तिः कापि न प्रदर्शिता पूर्वपक्षयुक्तिः ईक्षत्यधिकरणे पूर्वपक्षयुक्तिः कापि न प्रदर्शिता तत्र उच्यते यतो वाचो निवर्तन्ते इत्येव श्रुतिः अत्र युक्तित्वेन स्वीक्रियते इति यतः अशब्दत्वं हि तत्र पूर्वपक्षयुक्तिः तत्र उच्यते तर्हि यतो वाचो निवर्तन्ते इति तर्हि सिद्धान्तः लिङ्गात् इति स्यात् लिङ्गं हि श्रुतेः पूर्वपक्षश्चेत् लिङ्गात् समाधानं भवति अयं तावत् सूत्राणां क्रमः भवति लिङ्गं तावत् अत्र लिङ्गं तावत् नास्ति न दृश्यते इति चेत् तत्र उच्यते पूर्वपक्षिभिः शङ्क्येत यतो तत्र अथ कस्मादुच्यते ब्रह्म इति तस्मादुच्यते परं ब्रह्मेति श्रुतिम् उपष्टम्भ्य अवलम्ब्य युक्तिः तत्र पूर्वपक्षिणा प्रदर्श्यते सिद्धान्ते प्रदर्श्यते इति चेत् तर्हि श्रुतेः इति उत्तरं स्यात् ईक्षतेः इति उत्तरं न स्यात् किञ्च श्रुतिः तावत् विप्रतिषिद्धा भवति अन्यथा सिद्धा भवति यतः श्रुतेः बहुअर्थकल्पनं तु दृश्यते चेत् लिङ्गमपि तादृशमेव वर्तते अत्र ईक्षणीयत्वं तावत् सुलभ निर्वाक्यं न दृश्यते ईक्षते इत्यस्य ईक्षणीयत्वमर्थो वा अत्र सुलभनिर्वाहः अत्र न दृश्यते इति
ತತ್ರ ಅನ್ಯೋಪಿ ದೋಷ ಉಚ್ಯತೆ ಅಶಬ್ದಂ ಇತ್ಯನೇನ ಪ್ರತಿಬಂಧ ವರ್ತತೆ. ಅಶಬ್ದಮಿತಿ ಶ್ರುತಿ ಪ್ರತಿಬದ್ಧನಾತಿ ತತ್ರ ತು ಶಬ್ದವಾಚ್ಯತ್ವ ನಿಷೇಧ ಕ್ರಿಯತೆ ಇತಿ ತತ್ರ ವ್ಯಾಸತೀರ್ಥೈಃ ಏವಂ ತತ್ರ ನಿರ್ವಾಹ ಕೃತಃ. ಅಶಬ್ದಂ ಇತ್ಯತ್ರ ಅದ್ಭುತ ನಿರ್ವಾಹ ಮಯ ಅರ್ಥಃ सम्यक् गृहीतो वा इति भवन्तः आचार्याः एकवारं निवेदितम् इदानीमेव. अशब्दम् इत्यत्र शब्दवाच्यत्वनिषेधः भवति वा न वा? शब्दवाच्यत्वं यदि निषिध्यते यदि निषिध्यते तर्हि गङ्गाशब्द अवाच्यस्य गङ्गात्वाभाववत् शब्द अवाच्यस्यापि गङ्गाशब्द अवाच्यस्य गङ्गात्वाभावः इव शब्द अवाच्यस्य अशब्दत्वाभावः स्यात्. अशब्दशब्दावाच्यस्य अशब्दमिति श्रुत्या शब्दवाच्यत्वम् इति शङ्करपादभूषणेऽपि इदम् अनूदितं वर्तते. अशब्दशब्देन शब्दवाच्यत्वम् इति निषिध्यते तर्हि एवम् अशब्दावाच्यत्वं स्यात्. एवम् अशब्दशब्दावाच्यत्वं तर्हि किमायाति अशब्दत्वाभावः स्यात् शब्दवाच्यत्वं स्यात्. यदि शब्दवाच्यत्वं न निषिध्यते अशब्दमित्यत्र शब्दवाच्यत्वमिति न निषिध्यते तर्हि इष्टसिद्धिः इति तत्र व्यासतीर्थैः भणितम्. तत्र यदि तत्त्वमताण्डकाराः ब्रुवन्ति तत्र एते वदन्ति गङ्गात्वं निमित्तीकृत्य गङ्गाशब्दवाच्यत्वं गङ्गायां भवति. यदि गङ्गाशब्दवाच्यत्वम् अन्यत्र नास्ति तर्हि गङ्गात्वाभावः सुपन्नः. गङ्गात्वं प्रवृत्तिनिवृत्तीकृत्य हि गङ्गापदवाच्यत्वम् उपाद्यते. गङ्गापदवाच्यत्वाभावेन हि गङ्गात्वाभावः उपन्नः. अत्र हि अशब्दम् इत्यत्र शब्दवाच्यत्वाभावं निमित्तीकृत्य इदं पदं प्रवृत्तम्. शब्दवाच्यत्वाभावो नाम शब्दवाच्यत्व सामान्याभावः. तत्र स्वाक्षशब्दवाच्यत्वाभावोऽपि अन्तर्गतः. अशब्दमिति शब्दवाच्यत्वाभावोऽपि अन्तर्गतः. एवञ्च अशब्दमिति स्ववाच्यत्वाभावं निमित्तीकृत्य तत्र प्रवर्तमानम् इदम् अशब्दपदम् कथम् अशब्दत्वाभावं साधयेत् इति तेषाम् अभिप्रायः. तत्र दृष्टान्त तत्र उच्यते अशब्दमिति श्रुतिः शब्दशून्यत्वमेव वदति न हि शब्दावाच्यत्वं वदति. अतो न विरोधः. यतः अशब्दम् अस्पर्शमरूपमव्ययम् इत्यत्र अस्पर्शपदसमभिव्याहृतम् इदं पदं शब्दावाच्यत्वं बोधयितुं न समर्थम्. अतो न विरोधः इति चेत् यतो वाचो निवर्तन्ते इति श्रुतिरपि अप्राप्यवनसा सह आनन्दं ब्रह्मणो विद्वान् इति पर्यवस्यति इयं श्रुतिः. किञ्च अन्यत्र मनो वा इमागं सद्यः पर्याप्तुमर्हति मनः परिभवितुमथ ब्रह्म वदन्ति इत्यत्र तत्र तु मनोगोचरत्वाभावः प्रतिपाद्यते श्रुत्या. किञ्च श्रुत्यन्तर अनुसारेण यतो वाचो निवर्तन्ते इत्यपि श्रुतिः वाङ्मनसा परिच्छेद्यत्वं ब्रह्मणः वदति. अतः तत्रापि विरोधः नास्ति. कथं पूर्वपक्षस्य उत्थानम्? यतो वाचो निवर्तन्ते इति श्रुत्या अशब्दत्वस्य शब्दावाच्यत्वस्य पूर्वपक्षविषयस्य उत्थानमिति वक्तव्यम्. परन्तु तस्यापि श्रुतेः अशब्दमिति श्रुतिवत् तत् अन्यार्थवर्णनम् यदि क्रियते तर्हि पूर्वपक्ष उत्थानं कथमिति. अन्यत् सर्वं त्यज्यते. तत्र अन्यमपि शीर्षकं मह्यं दत्तमस्ति. 5 निमेषेषु समापयामि. नहीं सर मया तो ದೇವನಾಥಾಚಾರ್ಯರು ತತ್ವಮಾರ್ತಾಂಡದಲ್ಲಿ ಹೇಳಿದ ಕೆಲವು ಆಕ್ಷೇಪಗಳನ್ನು ಮುಂದೆ ಇಟ್ಟಿದ್ದಾರೆ. ದ್ವೈತ ಸಿದ್ಧಾಂತದಲ್ಲಿ ಬ್ರಹ್ಮನು
ಶಬ್ದ ಅವಾಚ್ಯ ಅನ್ನೋದನ್ನ ಈಕ್ಷತೆ ನ ಅಶಬ್ದಂ ಅನ್ನೋ ಸೂತ್ರ ನಿರಾಕರಣೆ ಮಾಡ್ತದೆ. ಅರ್ಥಾತ್ ಬ್ರಹ್ಮ ಸಕಲ ಶಬ್ದ ವಾಚ್ಯ ಅಂತ ಸಮರ್ಥನೆ ಮಾಡೋದಕ್ಕೋಸ್ಕರ ಈ ಸೂತ್ರ ಇದೆ. ಇದರ ಮೇಲೆ ಆಕ್ಷೇಪ ಏನು ಅಂದರೆ, ಇಲ್ಲಿ ಪೂರ್ವದಲ್ಲಿ ಬ್ರಹ್ಮನಿಗೆ ಸಕಲ ಗುಣಪೂರ್ಣತ್ವಾದಿಗಳನ್ನು ಹೇಳಿದಾಗ ಶಬ್ದ ವಾಚ್ಯತ್ವ ಪ್ರಸ್ತುತ ಆಗಿದೆ ಹೊರತು ಅವಾಚ್ಯತ್ವ ಪೂರ್ವಪಕ್ಷಕ್ಕೆ ಯುಕ್ತಿನೇ ಇಲ್ಲ. ಅಂದ್ರೆ ಅವಾಚ್ಯ ಅಂತ ಹೇಳೋದಕ್ಕೆ ಒಂದು ಸಮರ್ಥನೆ ಇಲ್ಲ, ಪೂರ್ವಪಕ್ಷನೇ ಸರಿಯಲ್ಲ ಅಂತ ಒಂದು ಆಕ್ಷೇಪ. ಎರಡನೇದು, ಈ ಸೂತ್ರದಲ್ಲಿ ಬ್ರಹ್ಮ ಅಶಬ್ದಂ ನ ಈಕ್ಷತೆ ಅಂತ ಬ್ರಹ್ಮನು ಶಬ್ದ ವಾಚ್ಯ ಅನ್ನೋದಕ್ಕೆ ಕೊಟ್ಟ ಕಾರಣ ಈಕ್ಷತೆ ಅಂತ. ಆ ಈಕ್ಷತೆ ಅಂದ್ರೆ ಏನು? ದ್ವೈತ ಭಾಷ್ಯ ಸ್ತುತಿಯನ್ನು ಉದಾಹರಣೆ ಮಾಡಿದೆ. ಪರಾತ್ಪರಂ ಪುರುಷಯಂ ಪುರುಷ ವೀಕ್ಷತೆ. ಈಕ್ಷತೆ ಅಂದ್ರೆ ವಿಶಿಷ್ಟಾದ್ವೈತ ಸಿದ್ಧಾಂತದ ಪ್ರಕಾರ ಬ್ರಹ್ಮನ ಅಪರೋಕ್ಷ ಜ್ಞಾನ ಇಲ್ಲ, ಜ್ಞಾನದ ಪರಾಕಾಷ್ಠನೇ ಅಪರೋಕ್ಷ ಅಂತ ಅವರು ಕರೀತಾರೆ. ಅಂದ್ರೆ ಈಕ್ಷತೆ ಅನ್ನೋದಕ್ಕೆ ಆ ಸಿದ್ಧಾಂತದ ಪ್ರಕಾರ ಜ್ಞಾನ ವಿಷಯ ಅಂತ ಅರ್ಥ ಮಾಡಿದ್ರೆ, ಜ್ಞಾನ ವಿಷಯ ಆಗಬೇಕಾದರೆ ಅವನು ಶಬ್ದವಾಕ್ಯ ಹಾಕಾಗಬೇಕು. ಇನ್ನು ದ್ವೈತ ಸಿದ್ಧಾಂತದ ರೀತಿಯಿಂದ ಈಕ್ಷತೆ ಅಂದ್ರೆ ನಮ್ಮ ಅಪರೋಕ್ಷ ಅಂತ ನೀವು ಅರ್ಥ ಮಾಡೋದಾದ್ರೆ, ಬ್ರಹ್ಮನನ್ನ ಕಣ್ಣಿಂದ ಕಾಣಬೇಕಾದ್ರೆ ಅವನು ಶಬ್ದವಾಕ್ಯ ಹಾಕಾಗಬೇಕು. ಅಂದ್ರೆ ಈಕ್ಷತೆ ಅನ್ನೋ ಹೇತು ಅಶಬ್ದಂ ನ ಅನ್ನೋ ಸಾಧ್ಯವನ್ನು ಸಮರ್ಥಿಸಿಕೊಡೋದು ಹೇಗೆ ಅಂತ ಇದು ಎರಡನೇ ಪ್ರಶ್ನೆ. ಮೂರನೇ ಪ್ರಶ್ನೆ, ಇಲ್ಲಿ ದ್ವೈತ ಸಿದ್ಧಾಂತ ಈಕ್ಷತೆಯರ್ ನಾ ಶಬ್ದಂ ಅನ್ನೋದಕ್ಕೆ ಒಂದು ಶ್ರುತಿವಾಕ್ಯ, ಗೌಣಕ್ಕೆ ನಾಲ್ಕು ಶಬ್ದ ಅನ್ನೋದಕ್ಕೆ ಇನ್ನೊಂದು ಶ್ರುತಿವಾಕ್ಯ, ತನ್ನಿಷ್ಟಕ್ಕೆ ಮೋಕ್ಷೋಪದೇಶ ಅದಕ್ಕೆ ಇನ್ನೊಂದು ಶ್ರುತಿವಾಕ್ಯ. ಅಧಿಕಾರ ಒಂದೇ, ವಿಚಾರ್ಯವಾದ ವಾಕ್ಯಗಳು ಬೇರೆ ಬೇರೆ. ಒಂದೇ ವಾಕ್ಯವನ್ನು ತೆಗೆದುಕೊಂಡು ಅದರ ಮೇಲೆ ಆಕ್ಷೇಪ ಮಾಡಬಹುದಂತಹ ಒಂದು ವಾಕ್ಯ ಇದೆ. ದ್ವೈತ ಸಿದ್ಧಾಂತನೇ ಉದಾಹರಣೆ ಮಾಡಿದೆ. ತಮೇವೇಕಂ ಜಾನಥ ಆತ್ಮಾನಂ ಅನ್ಯಾವಾಚೋ ವಿಮುಂಚಥ. ಇಲ್ಲಿ ಈಕ್ಷತಿ ಶ್ರವಣವೂ ಇದೆ, ಆತ್ಮಶಬ್ದನೂ ಇದೆ, ಮತ್ತೆ ತನ್ನಿಷ್ಟಕ್ಕೆ ಮೋಕ್ಷೋಪದೇಶನೂ ಇದೆ, ಹೇತ್ವಾರ್ಜನನು, ಎಲ್ಲ ಹೇತುಗಳು ಇರುವಾಗ ಈ ಒಂದೊಂದು ಸೂತ್ರಗಳಿಗೆ ಒಂದೊಂದು ವಿಷಯ ವಾಕ್ಯವನ್ನು ತೆಗೆದುಕೊಂಡು ತುಂಬಾ ಗಲಿಬಿಲಿ ಮಾಡಿದಿರಿ ಅಂತ ಇದೊಂದು ಆಕ್ಷೇಪ. ಪ್ರಧಾನವಾದ ಆಕ್ಷೇಪ, ಬ್ರಹ್ಮನು ಅಶಬ್ದಂ ನ ಅನ್ನೋದಕ್ಕೆ ನಾವು ಶಬ್ದ ಅವಾಚ್ಯಂ ನ ಅಂತ ಅರ್ಥ ಮಾಡ್ತೀವಿ. ಶಬ್ದ ಅವಾಚ್ಯಂ ನ ಅಂತ ಯಾವತ್ತು ನಿಷೇಧ ಮಾಡಿದ ಕೂಡಲೇ ಶಬ್ದವಾಕ್ಯತ್ವ ಸಾಮಾನ್ಯ ಅಭಾವ ತಿಳಿಯಿತು. ಯಾವುದೇ ಶಬ್ದದಿಂದಲೂ ಅವನ ವಾಕ್ಯನಲ್ಲ ಅಂತ. ಅಂದ್ರೆ ಅಶಬ್ದ ಶಬ್ದವಾಕ್ಯತ್ವವನ್ನು ನಿಷೇಧ ಮಾಡಿದಂಗಾಯಿತು. ನೀವು ಅಶಬ್ದ ಶಬ್ದವಾಕ್ಯತ್ವವನ್ನು ನಿಷೇಧ ಮಾಡಿದ್ರೆ ಶಬ್ದವಾಕ್ಯತ್ವನೇ ಬಂತು. ನಿಷೇಧ ಮಾಡಲಿಲ್ಲ ಅಂದ್ರೆ ಅಶಬ್ದತ್ವವನ್ನು ನಿರಾಕರಣೆ ಮಾಡಿದಂತೆ ಹಾಗಾಯಿತು. ಇದು ಇನ್ನೊಂದು ಆಕ್ಷೇಪ. ಕೊನೆ ಆಕ್ಷೇಪ ಅಂತಿಮ ನೈವ ಪೃಷ್ಟಂ ಅಂತಿಮ ಆಕ್ಷೇಪ. ಇಲ್ಲಿ ಪೂರ್ವಪಕ್ಷ ಯುಕ್ತನೇ ಇಲ್ಲ. ಶಬ್ದ ಅವಾಚ್ಯ ಅಂತ ಹೇಳೋದಕ್ಕೆ ಒಂದು ಪೂರ್ವಪಕ್ಷ ಯುಕ್ತಿನೇ ಇಲ್ಲ. ನೀವು ಹೇಳೋದು ಅಶಬ್ದ ಮಸ್ಪರ್ಶ ಮರೂಪ ಮೌವ್ಯಂ ಅನ್ನೋದು ಅಶಬ್ದ ಅಂತಿದೆ, ಶಬ್ದ ಅವಾಚ್ಯ ಅಂತ ಶ್ರುತಿ ಹೇಳ್ತಾ ಇದೆ ಅಂತ. ತಪ್ಪದು. ಅರೂಪಂ ಅಂದ್ರೆ ಏನು? ರೂಪ ಇಲ್ಲ ಅಂತ ಅರ್ಥ. ಅಶಬ್ದಂ ಅಂದ್ರೆ ಏನು? ಶಬ್ದ ಇಲ್ಲ ಅಂತ ಅರ್ಥ. ಅಶಬ್ದಂ ಅಸ್ಪರ್ಶಂ ಅರೂಪಂ, ರೂಪ ಗುಣ ಇಲ್ಲ, ಶಬ್ದ ಗುಣ ಇಲ್ಲ, ಸ್ಪರ್ಶ ಗುಣ ಇಲ್ಲ, ಈ ಅರ್ಥ ಹೊರತು ಶಬ್ದ ವಾಚ್ಯ ಅಲ್ಲ ಅಂತ ಹೇಗೆ ಅರ್ಥ ಮಾಡ್ತೀರಿ? ಅಂದ್ರೆ ಈ ಶ್ರುತಿಯನ್ನ ಆಧಾರವಾಗಿಟ್ಟುಕೊಂಡು ಬ್ರಹ್ಮನ ಶಬ್ದವಾಚ್ಯ ಅಲ್ಲ ಅಂತ ಹೇಳಲಿಕ್ಕೆ ಬರೋದು. ಇನ್ನು ಯಥೋ ವಾಚೋ ನಿವರ್ತಂತೆ ಅನ್ನೋದು ಬ್ರಹ್ಮನಿಗೆ ವಾಚ್ಯತ್ವವನ್ನು ನಿಷೇಧ ಮಾಡಿದೆ ಅಂತ ನೀವು ಹೇಳಬೇಕು. ಆದರೆ ಯಥೋ ವಾಚೋ ನಿವರ್ತಂತೆ ಅಪ್ರಾಪ್ಯ ಮನಸಾತಃ ಆನಂದಂ ಬ್ರಹ್ಮಣೋ ವಿದ್ವಾನ್, ಅಲ್ಲಿ ಬ್ರಹ್ಮನಿಗೆ ಪುನಃ ವಿದ್ವಾನ್ ಅಂತ ಜ್ಞಾನ ವಿಜಯತ್ವವನ್ನು ಹೇಳಿದೆ. ಅಂದ್ರೆ ಅಲ್ಲಿಯೂ ಕೂಡ ವಾಚ್ಯತ್ವ ನಿಷೇಧ, ಸಂಪೂರ್ಣವಾಗಿ ವಾಚ್ಯತ್ವ ನಿಷೇಧವನ್ನು ಮಾಡಲಿಕ್ಕೆ ಬರೋದಿಲ್ಲ. ಆದ್ರಿಂದ ಬ್ರಹ್ಮನಲ್ಲಿ ವಾಚ್ಯತ್ವ ಇಲ್ಲ ಅಂತ ಪೂರ್ವಪಕ್ಷ ಮಾಡಲಿಕ್ಕೆ ನಿಮಗೆ ಆಧಾರನೇ ಇಲ್ಲ. ಮಾಡಿದಿರಿ ಅಂತ ಇಟ್ಕೊಳ್ರಿ, ಉತ್ತರ ಏನ್ ಕೊಡ್ತೀರಿ? ಶ್ರುತಿಯ ಆಧಾರದಿಂದ ಪೂರ್ವಪಕ್ಷ ಮಾಡಿದಿರಿ. ಶ್ರುತಿಯ ಆಧಾರದಿಂದ ಪೂರ್ವಪಕ್ಷವನ್ನು ಮಾಡಿದಾಗ ಶ್ರುತಿಯಿಂದಲೇ ಖಂಡನೆ ಮಾಡೋದಾದ್ರೆ ಈಕ್ಷತೈಹಿ ಅಂತ ಹೇಳಬಾರದು, ಶ್ರುತೈಹಿ ಅಂತ ಹೇಳಬೇಕು. ಆದ್ರಿಂದ ಲಿಂಗದಿಂದ ಮಾಡ್ತೀರಿ ಅಂದ್ರೆ ಲಿಂಗ ಇಲ್ಲ. ಅದರಿಂದ ಪೂರ್ವಪಕ್ಷಕ್ಕೆ ಯುಕ್ತಿ ಇಲ್ಲ. ನೀವು ಪೂರ್ವಪಕ್ಷ ಮಾಡಿದ್ರೂ ಕೂಡ ಉತ್ತರ ಕೊಡಲಿಕ್ಕೆ ಬೇಕಾದ ಸಾಮಗ್ರಿ ನಿಮ್ಮಲ್ಲಿಲ್ಲ. ಆದ್ರಿಂದ ಈಕ್ಷತ್ಯಧಿಕರಣಕ್ಕೆ ಬ್ರಹ್ಮನಲ್ಲಿ ಅವಾಚ್ಯ ನಿರಾಸ ಮಾಡಲಿಕ್ಕೆ
ವಾಕ್ಯತ್ವ ಸಮರ್ಥನೆ ಮಾಡಲಿಕ್ಕೆ ಈ ಅಧಿಕರಣ ಇದೆ ಅಂತ ಹೇಳೋದು ಕಷ್ಟ ಆಗುತ್ತೆ ಅಂತ ಇವಿಷ್ಟು ಆಕ್ಷೇಪಗಳನ್ನು ಒಂದೇ ಉಸಿರಿನಲ್ಲಿ ವಿಶ್ವನಾಥಾಚಾರ್ಯರು ಮಾಡಿದ್ದಾರೆ. ಇದಕ್ಕೆ ಪುರಾಣಿಕರು ಕ್ರಮೇಣ ಉತ್ತರವನ್ನ ಹೇಳ್ತಾರೆ. ಈಕ್ಷತಾಧಿಕರಣೆ पूर्वपक्षयुक्ति सापि नास्ति इति प्रथमं तावत् अत्र आचार्याणाम् अभिप्रायः एवं वर्तते. लिङ्गेन पूर्वपक्षः न कृतः. पूर्वपक्षप्राप्त युक्तिः कापि अन्या नास्ति. केवलं श्रुत्यर्थ अपरिज्ञानात् पूर्वपक्षिणा पूर्वपक्ष क्रियते. श्रुतिश्च अशब्दम् स्पर्शम् अरूपम् अव्ययम् इति वदति. कोऽर्थः? केवलं शब्दाभावः रूपाभावः इत्येवं नार्थः. यथा वा परभाष्यकारिः अशब्दम् इत्यस्य शब्दप्रतिपाद्यत्वाभावः इत्यादि अर्थः क्रियते. एवमेव तत्तत् गुणविशिष्ट इन्द्रिय अवेद्यत्वमपि अर्थः. अशब्दम् इत्युक्ते शब्दाभावः तथा शब्दगुणकश्रोत्रेन्द्रिय अग्राह्यत्वमपि अर्थः. अरूपम् इत्यस्य रूपाभावः रूपगुणक चक्षुरिन्द्रिय अग्राह्यत्वम्. एवमेव शब्द प्रतिपाद्यत्वाभावोऽपि अर्थः. किं न स्यात्? यतः यतो वाचो निवर्तन्ते इत्यादयः श्रुतयः सिद्धान्तरीत्या अर्थवर्णनं वा इदम्? सिद्धान्तरीत्या न, पूर्वपक्षरीत्या, पूर्वपक्षयुक्तिः. सिद्धान्तरीत्या अशब्दम् इत्यस्य शब्दगुणक आकाश सिद्धान्तरीत्या सः अर्थः अंगीक्रियते. उत्तरार्धं समन्वयते अशब्दम् स्पर्शम् अरूपम् अव्ययम् गुणाभावात् तत्तद्गुणक इन्द्रिय उत्तरार्धम् एवमपि अर्थः भवति. एवञ्च यतो वाचो निवर्तन्ते इत्यादि श्रुतिं दृष्ट्वा पूर्वपक्षिणः भ्रमः जातः. अत्र अवाच्यत्वमेव किन्न स्यात्? यद्यपि अत्र विरोधः एव भवति. शब्दवाच्यत्वं नास्ति इत्युक्ते अशब्दम् इति वदति. अशब्दशब्दवाच्यत्वम् आयातं किल? एवं विरोधः भवत्येव. एवं विरोधम् अगणयित्वा सः शब्दलक्ष्यत्वम् अङ्गीकरोति. शब्दवाच्यत्वं मास्तु. यथा वा सिद्धान्ते शब्दवाच्यत्वाभावेपि शब्दलक्ष्यत्वम् अङ्गीकृतम्. एवमेव सर्वे शब्दाः निर्गुणे विषये, त्रिगुणे विषये नाम त्रिगुणरहिते सर्वोत्तमे नारायणे विषये. आचार्यः लक्ष्यत्वे स्वीकृते शास्त्रस्य अनारम्भणीयत्वे का अनुपत्तिः? इदानीं तत्र तटस्थतया पृच्छ्यते अस्माभिः शब्दलक्ष्यत्वं ब्रह्मणा उच्यते इति वा अन्यैरुच्यते इति वा न. सामान्यतः इदानीं शब्दवाच्यत्वं नास्ति पूर्वपक्षिणः मते, शब्दलक्ष्यत्वम् अस्ति मन्यताम्. शब्द अवाच्यस्यापि शब्दबोध्यस्य संसर्गस्य प्राशस्त्यस्य च विचारः दृश्यते पूर्वमीमांसायाम् अन्यत्र वर्तते. अतः शब्द अबोध्यस्य शब्दलक्ष्यस्य विचारे क्रियमाणे का अनुपत्तिः? शब्द इदानीम् अस्माकम् अस्य अधिकरणस्य प्रयोजनं किम् इत्युक्ते पूर्वं तत्तु समन्वयात् इत्युक्तम्. संशब्दार्थः एवमस्ति. सकलशब्द मुख्यार्थः भगवान्. संशब्दस्य साकल्यं मुख्यत्वं च कदाचित् समापयन्तु. चित्रान् प्रश्नान् यदा समापयन्ति तदनन्तरं एवञ्च तत्र पूर्वपक्षयुक्ते का इत्युक्ते केवलं श्रुति वेदवाक्यदर्शनेन आपाततः प्रतीकार्थम् आदाय पूर्वपक्षी शङ्कां कुरुते. अनेन
अनेन उत्तरेण इयं शङ्कापि परिहृता पूर्वं तावत् परमात्मनः सकल शब्दवाच्यत्वं समन्वयाधिकरणे पूर्वमुक्तं पुनः सा शङ्का इत्युक्ते इयमेव शङ्का अशब्दमस्पर्शमरूपमवेयम् इत्यादि श्रुतयः सन्ति तथा यतो वाचो निवर्तन्ते इत्यपि वर्तन्ते तर्हि श्रुत्या पूर्वपक्षिते श्रुत्यैव सिद्धान्तः करणीयः एवमपि भवद्भिः पृष्टम् सुतत्वाच्च इति वक्तव्यं भवति तथा मया नोक्तम् श्रुत्या पूर्वपक्ष क्रियते चेत् लिङ्गेन उत्तरं दीयते आकाश तल्लिङ्ग अत एव प्राणः इत्यादौ श्रुतिः यत्र तावत् तत्र सन्दिग्धार्थं बोधयति सन्देहं जनयति तत् लिङ्गं प्रमाणम् इत्युच्यते किल तथा इदानीम् अभिप्रायः अयम् अस्माकमेव अस्मद्गोष्ठ्या एवं श्रुत्या पूर्वपक्षिते श्रुत्यैव समाधानं कर्तव्यं लिङ्गस्य सामर्थ्यं नास्ति श्रुत्यैव समाधानं कर्तव्यं तथा नास्ति श्रुतिः यदा उदाह्रियते सरि वस्तु सामर्थ्यं रूपं यद् लिङ्गं भवति श्रुत्यपेक्षया बलवत् तदानीमेव तद्विचारान्तरमिति वस्तुसामर्थ्यमिति न वस्तुसामर्थ्यमिति न व्याप्त्या बोधकं न तु वस्तुसामर्थ्यं मीमांसा प्रविशति अन्ते वदन्तु नाम तत्र श्रुत्या पूर्वपक्षे कृते श्रुतिः काचन उदाहर्तव्या भवति श्रुतेव उच्यताम् किमिति ईक्षते इति लिङ्गमुच्यते इति प्रश्नः तत्र इदं समाधानं श्रुतिरेव तत्र समाधानतया अस्माकं विवक्षिता तत्र उपट्टम्बक अनुमान बलेनैव सा साधयति अन्यथा सन्देहमेव उत्पादयति श्रुत्या पूर्वपक्षिते अन्या श्रुतिः उदाह्रियते समबलत्वेन तस्य समाधानं न स्यात् पूर्वपक्षिणा तदर्थं लिङ्गं किञ्चित् उपट्टम्बकतया अस्माभिः उदाह्रियते ईक्षते इति लिङ्गं भवति इदानीम् ईक्षते इति लिङ्गं कथम् इति द्वितीयः प्रश्नः तत्र उच्यते ईक्षणीयत्वं नाम ज्ञानगोचरत्वं न तु साक्षात् अपरोक्षतया दृश्यमानत्वं नैव विवक्षितम् अस्माभिः ईक्षणं नाम ईक्ष दर्शनाङ्कनयोः इत्येवं ज्ञानसामान्यवाचकं तथा न भवति ज्ञानसामान्यवाचकं यदि ईक्षशब्देन ईक्षते इत्युक्तदर्शनमपि तत्र दृश्यते तदापि तादृशदर्शनार्थम् अस्माभिः पूर्वं श्रवणं कर्तव्यं भवति श्रवण आत्मावारे द्रष्टव्यः तदर्थं श्रोतव्यः मन्तव्यः निधिध्यासितव्यः एवञ्च दर्शनसमानाकारध्यानार्थं वा दर्शनार्थं वा उभयथापि अस्माकं वाच्यत्वमन्तर औपनिषदस्य पुरुषस्य ज्ञानं शब्दतः न स्यात् परिशेषानुमानार्थम् एतत् प्रयुक्तते परिशेषानुमानेन ईक्षणीयत्वं तावत् स्वतन्त्रहेतुः न भवति मानान्तर अगोचरत्वे ईक्षणीयत्वं शब्दैकसमधिगम्यत्वं तत्र परिवर्तते एतदर्थं तत् इदानीम् ईक्षणीयत्वं कथं हेतुः ईक्षणीयत्वं कथं उक्तं श्रीमद्भिः उक्तं किल इदानीम् अनन्तरं अनन्तरं श्रुतिवाक्यानि भिन्नभिन्नानि वर्तन्ते अस्माकं तु परमात्मनः शब्दवाच्यत्वं केवलं साधनीयम् अस्मदुद्देशः यत्किञ्चित् विषयवाक्यम् आधृत्य तस्य तात्पर्यनिर्णयः अत्र न मृज्यते इदानीम् निर्गुणस्य परमात्मनः शब्दवाच्यत्वं साधनीयम् तस्य वाच्यत्वम् एकेनैव वाक्येन साधनीयमिति न नियमः अनेकैः वाक्यैः साधनीयम् तत्र क्वचित् ईक्षति शब्दः वर्तते क्वचित् आत्मशब्दः वर्तते क्वचित् हेयत्व अवचनं वर्तते अहेयत्व वचनं वर्तते एवञ्च तत्तत् लिङ्गाधारेण तत्तत् विषयवाक्यं तथा सर्वाणि लिङ्गानि एकत्र वाक्ये तदपि उदाहरणं सर्वाण्यपि विषयवाक्यानि
ಜಾತಂ किल तत्र मम अभिप्राय उच्यते किञ्चित् किञ्चित् पदार्थम् अनुद्यते ನಿಮಿಷದ್ವಯೇ ಮೂರು ಪ್ರಶ್ನೆಗಳಿಗೆ ಪುರಾಣಿಕರು ಉತ್ತರವನ್ನು ಕೊಟ್ಟಿದ್ದಾರೆ. ಇಲ್ಲಿ ಬ್ರಹ್ಮನು ಶಬ್ದ ಅವಾಚ್ಯ ಅನ್ನೋದಕ್ಕೆ ಏನು ಯುಕ್ತಿ ಇದೆ? ಯಾಕೆಂದ್ರೆ ತತ್ವ ಸಮನ್ವಯಾತೆಂಬಲ್ಲಿ ಬ್ರಹ್ಮನು ಸಕಲ ಶಬ್ದ ವಾಕ್ಯ ಅಂತ ನಿರ್ಧಾರ ಸೂತ್ರಕಾರರು ಮಾಡಿರುವಾಗ ಅವನು ಸಕಲ ಶಬ್ದ ವಾಕ್ಯ ಅಲ್ಲ ಅನ್ನೋದಕ್ಕೆ ಕೌಂಟರ್ ಆರ್ಗ್ಯುಮೆಂಟ್ಗೆ ಏನು ಪಾಯಿಂಟ್ ಇದೆ ಅಂತ ಮುಖ್ಯವಾಗಿ. ಅದಕ್ಕೆ ಪುರಾಣಿಕರು ಆಚಾರ್ಯರ ಭಾಷ್ಯದ ಮೇಲೆ ಕೊಟ್ಟ ಉತ್ತರ, ಇಲ್ಲೊಬ್ಬ ಪೂರ್ವಪಕ್ಷಿ ಬ್ರಹ್ಮನು ಸರ್ವಶಬ್ದ ವಾಕ್ಯ ಅಂತ ಹೇಳೋದಕ್ಕೆ ಹಾಗೆ ವೇದ ವಾಕ್ಯ ಇದೆಯೋ, ಅಶಬ್ದಂ ಅಸ್ಪರ್ಶಂ ಅರೂಪಂ ಅಶಬ್ದಂ ಅವನ ಶಬ್ದವಾಕ್ಯ ಅಲ್ಲ ಅಂತ ಹೇಳೋ ವೇದವಾಕ್ಯನೂ ಇದೆ. ಆದ್ದರಿಂದ ಈ ಅಶಬ್ದಂ ಅನ್ನೋದಕ್ಕೆ ಅವರ ಆಕ್ಷೇಪ ಅರೂಪಂ ಅಂದ್ರೆ ರೂಪ ಇಲ್ಲ ಅಂತ ಅರ್ಥ, ಕಲರ್ಲೆಸ್ ಅಂತ ಅರ್ಥ. ಅಶಬ್ದಂ ಅಂದ್ರೆ ಶಬ್ದ ಇಲ್ಲ ಅಂತ ಅರ್ಥ. ಶಬ್ದ ಇಲ್ಲ ಅಂದ್ರೆ ಅರೂಪಂ ಅಂದ್ರೆ ಕಲರ್ ಇಲ್ಲ ಅಂತ ಅರ್ಥ. ಅಷ್ಟೇ ಅಲ್ಲ, ರೂಪ ಗುಣ ಕಣ್ಣಿನದು ಗುಣ, ಉಳಿದೆಲ್ಲ ಇಂದ್ರಿಯಗಳಿಗಿಂತ ರೂಪ ಇರುವ ಇಂದ್ರಿಯ ಕಣ್ಣು. ಅರೂಪಂ ಅಂದ್ರೆ ರೂಪ ಇರುವ ಕಣ್ಣಿನಿಂದ ಕಾಣೋದಿಲ್ಲ, ಕಣ್ಣಿಗೆ ಕಾಣೋದಿಲ್ಲ ದೇವರು ಅಂತ ಅರ್ಥ. ದೇವರಲ್ಲಿ ರೂಪ ಇಲ್ಲ, ರೂಪವನ್ನು ತಿಳಿಸಿಕೊಡುವ ಕಣ್ಣಿಗೆ ಕಾಣೋದಿಲ್ಲ. ಅಶಬ್ದಂ ಅಂದ್ರೆ ದೇವರಲ್ಲಿ ಶಬ್ದ ಇಲ್ಲ, ಆಕಾಶದ ಗುಣ ಶಬ್ದ, ದೇವರಲ್ಲಿ ಶಬ್ದ ಅನ್ನೋ ಗುಣ ಇಲ್ಲ, ಅದರಂತೆ ಶಬ್ದದಿಂದ ಹೇಳಲಕ್ಕ ಆಗೋದಿಲ್ಲ ದೇವರನ್ನ, ಇದು ಅರ್ಥ. ಅಶಬ್ದಂ ಅನ್ನೋದಕ್ಕೆ ಶಬ್ದವು ವಾಚಕ ಅಲ್ಲ ಅನ್ನೋ ಅರ್ಥನೂ ಮಾಡಬಹುದು. ಅದಕ್ಕೆ ಸಮರ್ಥನೆಯಾಗಿ ಶ್ರುತಿ ಯಥೋ ವಾಚೋ ನಿವರ್ತಂತೆ, ದೇವರ ಬಳಿಗೆ ಮಾತುಗಳು ಹೋಗಲಾರವು, ವಾಪಸ್ ಬರ್ತವೆ. ಈ ಶ್ರುತಿಯ ಆಧಾರದಿಂದ ಅಶಬ್ದಂ ಅನ್ನುವ ಶಬ್ದದಿಂದ ಬ್ರಹ್ಮನು ತತ್ವ ಸಮನ್ವಯ ಸೂತ್ರಕಾರರು ಹೇಳಿದರೂ ಕೂಡ ಶ್ರುತಿ ಬ್ರಹ್ಮನ ಶಬ್ದವಾಕ್ಯ ಅಲ್ಲ ಅಂತ ಹೇಳ್ತಾ ಇದೆ. ಆದ್ರಿಂದ ಶಬ್ದವಾಕ್ಯ ಅಲ್ಲ ಅಂತ ಹೇಳೋದಕ್ಕೆ ಒಂದು ಕೌಂಟರ್ ಆರ್ಗ್ಯುಮೆಂಟ್ಗೆ ಒಂದು ಪಾಯಿಂಟ್ ಇದೆ. ಆದ್ರಿಂದ ಇಲ್ಲಿ ಪೂರ್ವಪಕ್ಷ ಸರಿ. ಇನ್ನು ಎರಡನೇ ಪ್ರಶ್ನೆ, ಬ್ರಹ್ಮನು ಈಕ್ಷಣೀಯ ಆದ್ರಿಂದ ವಾಕ್ಯ ಏನ್ ಸಂಬಂಧ ಅಂತ. ಕಣ್ಣಿನಿಂದ ನೋಡಬಹುದಾದ್ರಿಂದ ದೇವರನ್ನ ಶಬ್ದದಿಂದ ಹೇಳಬಹುದು, ಏನ್ ಸಂಬಂಧ ಅಂತ ಪ್ರಶ್ನೆ. ಇಲ್ಲಿ ಈಕ್ಷತೆ ಅಂದ್ರೆ ಕಣ್ಣಿನಿಂದ ನೋಡಬಹುದು ಅಂತ ಅರ್ಥ ಅಲ್ಲ. ಈಕ್ಷತೆ ಅಂದ್ರೆ ದೇವರನ್ನ ತಿಳಿಯಬಹುದು ಅಂತ ಅರ್ಥ. ದೇವರನ್ನು ತಿಳಿಯಬಹುದಾದ್ರಿಂದ ದೇವರು ಶಬ್ದವಾಕ್ಯನಾಗಿದ್ದಾನೆ ಅಂತ ಅರ್ಥ. ಅದು ಹಾಗೆ ದೇವರನ್ನ ತಿಳಿಬೇಕು, ಕಣ್ಣಿಗೆ ಕಾಣಿಸಲ್ಲ, ಅವನ ಕಿವಿಗೆ ಕೇಳಿಸಲ್ಲ, ನಾಲಿಗೆ ಮುಟ್ಟಲ್ಲ, ಕೈಗೆ ಮುಟ್ಟಕ್ಕಾಗಲ್ಲ, ಹೇಗೆ ತಿಳಿಬೇಕು? ತಿಳಿಬೇಕು ಅಂತ ಹೇಳ್ತಾ ಇದೆ ಉಪನಿಷತ್ತು, ಯಾವ ಇಂದ್ರಿಯಕ್ಕೂ ಕಾಣೋದಿಲ್ಲ. ಹಾಗಾದ್ರೆ ಅವನ ತಿಳಿಯೋಕ್ಕೆ ಮಾಧ್ಯಮ ಆಧಾರ ಶಬ್ದ ಮಾತ್ರ. ಅಂತ ಶಬ್ದದಿಂದಲೂ ವಾಕ್ಯ ಅಲ್ಲದಿದ್ರೆ ದೇವರನ್ನು ತಿಳಿಯೋದು ಹೋಗಿಲ್ಲ. ಅಲ್ಲ, ದೇವರನ್ನ ತಿಳಿಯಬಹುದು ಅಂತ ಉಪನಿಷತ್ತು ಯಾವತ್ತು ಹೇಳ್ತೋ ಅವನ ಔಪನಿಷದಾದ್ರಿಂದ ಶಬ್ದದಿಂದ ವಾಚ್ಯನಾಗಿದ್ದಾನೆ ಅಂತ ಅನ್ನೋದನ್ನು ಕೂಡ ಒಪ್ಪಲೇಬೇಕಾಗತ್ತೆ ಅಂತ. ಇದು ಎರಡನೇ ಪ್ರಶ್ನೆಗೆ ಉತ್ತರ. ಮತ್ತೆ ಒಂದೊಂದು ಸೂತ್ರಗಳಿಗೆ ಒಂದೊಂದು ಉಪನಿಷತ್ತಿನ ವಾಕ್ಯವನ್ನು ನೀವು ತೆಗೆದುಕೊಂಡಿದ್ದೀರಿ, ಇದು ಅನುಚಿತ. ಅಂದ್ರೆ ಇಲ್ಲಿ ಯಾವ್ಯಾವ ಸೂತ್ರಕ್ಕೆ ಯಾವ್ಯಾವ ಉಪನಿಷತ್ತುಗಳನ್ನು ತಗೊಂಡಿದ್ದೇವೋ ಅವೆಲ್ಲವೂ ವಿಷಯ ವಾಕ್ಯ ಅಂತ ನಾವು ಪರಿಗಣನೆ ಮಾಡ್ತೇವೆ. ನಮಗೆ ಮುಖ್ಯವಾಗಿ ಇಲ್ಲಿ ಒಂದು ಶ್ರುತಿಯ ಸಮನ್ವಯ ನಮಗೆ ಉದ್ದೇಶ ಅಲ್ಲ. ಆನಂದಮಯ ಅಭ್ಯಾಸ ತನ್ನಲ್ಲಿ ಒಂದು ಪರ್ಟಿಕ್ಯುಲರ್ ಶ್ರುತಿಯ ಸಮನ್ವಯ ಮಾಡೋದು ಉದ್ದೇಶ. ಹಾಗೆ ಇಲ್ಲಿ ಶ್ರುತಿ ಸಮನ್ವಯ ಉದ್ದೇಶ ಅಲ್ಲ, ಇಲ್ಲಿ ಬ್ರಹ್ಮನು ಶಬ್ದ ವಾಕ್ಯ ಅಂತ ಸಮರ್ಥನೆ ಮಾಡುವ ಪ್ರಮೇಯ ನಮಗೆ ಮುಖ್ಯ. ಆ ಪ್ರಮೇಯಕ್ಕೆ ಪೋಷಕವಾದ ಯಾವ ಯಾವ ವಾಕ್ಯಗಳು ಸೂತ್ರದಲ್ಲಿ ಯಾವ ಯುಕ್ತಿಗಳನ್ನು ಹೇಳಿದ್ದಾರೆ ಅದಕ್ಕೆ ಬೇಕಾದಂತಹ ಶ್ರುತಿ ವಾಕ್ಯವನ್ನು ತೆಗೆದುಕೊಳ್ಳೋದು ದೋಷ ಅಲ್ಲ. ಒಂದೇ ವಿಷಯ ವಾಕ್ಯ ಇರಬೇಕಾದ ಅವಶ್ಯಕತೆ ಇಲ್ಲ ಅಂತ ಈ ಮೂರು ಉತ್ತರವನ್ನ ಪುರಾಣಿಕರು ಅದರ ಮೇಲೆ अस्मिन् विषये किञ्चित् उक्त्वा अनन्तरम् अन्यद् मम दत्तः विषयः अस्ति समापयामि. तत्र प्रथमतः एतैः किमुक्तं तत्तुसमन्वयादित्यत्र सर्वेषां शब्दानां समन्वयः जातश्चेदपि पूर्वपक्षः कथम् उत्थितः इति प्रश्ने तदुपरि शङ्का भवति. अशब्दमस्पर्शम् इत्यादि श्रुतिबलात् श्रुतेः अन्यार्थं गृहीत्वा अपार्थं गृहीत्वा एवं भवति इति यथेरुक्तम्. परन्तु तत्र श्रीमद्द्वैतवेदान्तभाष्ये केवलं तत्त्वसमन्वयादि इत्यत्र सर्वेषां शब्दानां ब्रह्मणि समन्वयः इति तु नोक्तम्. प्रथमतः अधिकरणद्वयेन वाच्यत्व अविनाभावः प्रदर्शितः जगत्कारणत्वस्य, अनन्तरं तत्र प्राणशास्त्रयोनित्वस्य च वाच्यत्व अविनाभावः तत्र प्रदर्शितः. अनन्तरं सर्ववाक्यस्थ सर्ववेदान्तवाक्यस्थ सर्वशब्दानां तत्र वाच्यत्वं तावत् अनेन सिद्ध्यति इति निष्कर्षकृतः. तत्र अयं निष्कर्षः तत्र जातः इति अहं भावये.
तदपि पङ्क्तिम् अहं न दृष्टवान् तत्र व्याप्यव्यापकभावः गृहीतः वाच्यत्वम् इदम् सर्ववेदान्तवाक्यत्व व्यापकम् वाचकत्वम् सर्ववेदान्त अस्तु नाम सर्ववेदान्तवाक्यत्व व्यापकम् भगवन्निष्ठम् वाच्यत्वम् सम्बन्धान्तरेण प्रतिपादकतासम्बन्धेन निरूपकतासम्बन्धेन तत्र भवति एवञ्च सर्ववेदान्तवाक्यानि सर्ववेदान्तवाक्यघटकपदानि एकैकमपि पदम् तत्र भगवद्वाचकमिति पूर्वं निर्णीतम् तत्र कथं सन्देहः आगतः इति मया प्रथमतः पृष्टम् भवदुक्तरीत्या मयापि त्रयः विषयाः समाप्यन्ते तदुपरि ईक्षणीयत्वं नाम ज्ञानकर्मत्वम् इति भवद्भिः उक्तम् ज्ञानकर्मत्वम् इत्यत्र अनुभूतिद्वयमस्ति एका अनुभूतिः चन्द्रिकायामेव अनुदिता तत्र पूर्वपक्षिणा ज्ञानकर्मत्वम् निर्गुणस्य स्वीक्रियते एव नास्ति इति कथं वृत्तिव्याप्यत्वं स्वीकृतमिति चन्द्रिकायाम् उक्तम् एकं समाधानम् अन्यच्च समाधानम् अन्यश्च पूर्वपक्ष तत्त्वमार्ताण्डकाराणाम् तत्र परात्परम् पुरुषयम् पुरुषम् वीक्षते इति वाक्यम् ततःपूर्वम् अभिध्यायीत इति वाक्यमस्ति तत् ध्यानफलत्वेन उच्यमानम् इदम् ईक्षणम् कथं तावत् श्रवणे पर्यवस्येत् इति तृतीयं तावत् तत्र तृतीयं भवति उपनिषद्वाक्यानि यथा यथं स्वीकर्तुं शक्यन्ते उक्तं किल तत्र अस्माकं विप्रतिपत्तिर्नास्ति प्रकृत्यभिकरणे तत्र सूत्राणाम् अन्यान्यानि वाक्यानि अस्माभिः भाष्यकारेषु उदाक्रियन्ते एव तथापि अत्र प्रश्नः सः नास्ति तत्र एकेन वाक्येनैव उपपत्तौ सत्याम् वाक्यद्वयं वाक्यत्रयं वा स्वीकृत्य किमर्थं तत्र अधिकरणस्य दीर्घीकरणम् अधिकरणं तु समाप्तम् यदि वाक्यं प्रथमतः एव तमेकं जानते इति वाक्यम् उपात्तं स्यात् अधिकरणं अमृतस्य एकस्यैको इति तन्निष्ठस्य मोक्षोपदेशः अस्ति अधिकरणं समाप्तम् तस्य प्रथमतः आत्मशब्दादित्यनेन आत्मन्यात्मानं पश्येदिति वाक्यमुपादाय अयं च आत्मशब्दः गौणेषु आत्मनि भवेत् वा इति अनन्तरं प्रश्नं विधाय तदनन्तरं सूत्रद्वयं तत्र असिद्धिशङ्कानिवारणार्थम् इति उच्यते किल किञ्च गौणश्चेदनात्मशब्दादित्यत्र आत्मशब्दस्तु विधिकरणः आत्मशब्दस्तावत् अर्थनिष्ठो नास्ति कथञ्चित् अर्थनिष्ठत्वम् उपपाद्यते चेत् प्रतिपाद्यतासम्बन्धे उपपाद्यते चेदपि श्वेताम् प्रथमसूत्रे एव अर्धं तिष्ठति उपपाद्यते चेदपि तत्र किं भवति यत्र ईक्षणीयत्वम् उक्तं तत्र आत्मशब्दः नास्ति ईक्षणीयो हि प्रतिज्ञातः परन्तु आत्मशब्दादिति खलु आत्मशब्दः अन्य शब्दान्तर उपलक्षणतया आत्मशब्दान्तर उपलक्षणतया केवलम् आचार्याः आत्मशब्दादिति भवद्भिः उपात्तः आत्मशब्दः आत्मन्येव आत्मानं पश्येदित्यत्र वर्तमान आत्मशब्दः स च पूर्वसूत्रार्थ घटकीभूते पक्षे कथं स्यात् प्रतिपाद्यता पुरुषः आत्मा एकः पुरुषः आत्मा इति अनर्थात् अनन्तरम् इदानीं विषयान्तरं गच्छामि तत्र तु मम तु दत्तः विषयः अन्योपि अस्ति आचार्य अत्र श्रीपादाः कञ्चन विषयं विशेषम् अज्ञापयन्ति परात्परं पुरुषयं पुरुषवीक्षते इत्यत्र भाष्ये प्रणमेन हरिं ध्यात्वा ज्ञानं प्राप्य चतुर्मुखा ब्रह्मलोकं समीप्य च ज्ञानं चतुर्मुखात् प्राप्य इति व्याख्यातः अयं मन्त्रः अयमर्थः अस्माभिः सम्यक् स्वीक्रियते ईक्षतिकर्मव्यपदेशात् सह इति सूत्रास्य विवरणे एवञ्च पुरुषमीक्षते इत्यस्य पुरुषं चतुर्मुख उपदेशेन जानाति इत्यर्थः अत्र भाष्यकारैरुक्तः साधकः साधनं सम्पूर्य ब्रह्मलोकम् अवाप्य चतुर्मुख उपदेशावाप्तिर्या अस्ति ईक्षते पुरुषे तत्र काचित् विप्रतिपत्तिः अस्मद्भाष्यरीत्या अस्ति कथमिति चेत् तदुच्यते
का अनुपत्तिः इति चेत् तत्र पुनः एकमात्र प्रणव उपासीनस्य ऐहिकलोकावाप्तिः द्विमात्र प्रणव उपासीनस्य आमुष्टिकलोकप्राप्तिः च उक्ता पूर्वम् ततः परम् एतस्मात् जीवघनात् तत्र तु जीवघनशब्दः तावत् चतुर्मुखम् वदति जीवसमष्टिरूपः चतुर्मुखम् वदति एतस्मात् जीवघनात् परात् परः किञ्चित् श्वेताम् तत्र अन्यदपि अस्ति आचार्यः तत्र तस्मिन् प्रकरणे अन्यदपि वाक्यमस्ति यत्तत् कवयो वेदयन्ते इत्यस्ति कवयः क्रान्तदर्शिनः सूरयः एते सूर्यभिर्दृश्यमानं च पदं वैष्णवं पदं वैकुण्ठलोकः एवञ्च अत्र परात्परं पुरुषं वीक्षते अत्र पुरिशयम् इत्यस्ति पुरिशयानम् अन्तर्यामि स्वरूपं पुरुषं ईक्षते नाम कदा ईक्षणं भवति इति चेत् वस्तुतः ईक्षणं तदानीं वैकुण्ठलोके एव भवति इदानीं तावत् अन्तर्यामिणं कोऽपि न ईक्षते अतः सत्यं तदपि अस्तु अनुकूलमेव तदपि अस्तु अनुकूलमेव मया कृपया शृण्वन्तु अत्र पुरुषयं पुरुषमीक्षते इत्यस्य चक्षुर्जन्यज्ञानविषयत्वं पुरुषस्य उच्यते जीवगणात् पुरुषमीक्षते जीवगणात् चतुर्मुखं प्राप्य तदुपदेशेन पुरुषं जानाति इत्यर्थः एवञ्च उपदेशेन पुरुषस्य ज्ञानं शब्दवाक्यत्वमन्तरानुपपद्यते इति कृत्वा ईक्षतेः अशक्तं न हेतुहेत्वद्भावः उपपद्यते इति संकरणानाम् तत्र मम तु एवम् अभिप्रायः वर्तते तत्र पूर्वम् अभिध्यानम् उक्तम् अभिध्यानानन्तरं तस्य वैषद्यमेव जायेत लोके एवं भवति इयमस्ति रीतिः कश्चित् ध्यायति ध्यानं यदि तावत् आचार्यस्य उच्यते अत्र कश्चित् ध्यायति ध्यानं तावत् तैलधारावत् अविच्छिन्नस्मृतिसन्ततिरूपं भवति इदं च ध्यानं तावत् पदे पदे क्रियमाणे सति विशदं जायते विशदं जायते इति तु सार्वलौकिकं सर्वैरपि स्वीक्रियते अभिध्यायीते इति प्रथमतः ध्यानम् उक्तम् ततः परं जायमानं वीक्षणं कीदृशं भवेत् इति चेत् तत्र द्विधा गतिः मया तत्र प्रतिपादिता एका गतिः तावत् श्रीवैकुण्ठलोके यद् दर्शनं भवति तद्भवति अथवा तत्त्वमार्ताण्डकारैः अन्या रीतिः उक्ता ध्यानस्यैव विशदतमत्वम् इत्युच्यते ध्यानस्य शान्ततेदो अस्तु नाम अस्मन्मते अयमर्थः स्वीकृतः ध्यानेन स्फुटीकृतोऽपि आत्मा चतुर्मुख उपदेशेनैव स्फुटतरं जायते अर्थान्तरम् उच्यते एवञ्च अस्मिन् अर्थे कृते ईक्षणस्य वाक्यत्वस्य च तस्मिन् अर्थे कृतेपि तद्ज्ञानं साधारणं ज्ञानं नास्ति ईक्षणं मास्तु तद्ज्ञानं ताद् विशदं ज्ञानं चतुर्मुख उपदेशानन्तरं जायमानं ज्ञानं विशदमेव शास्त्रबोधात्मकज्ञानं च वाच्यत्वमन्तरं ज्ञानानन्तरं किमर्थं शास्त्रबोधः अत्र तावत् फलत्वेन उच्यमानं ज्ञानं ध्यानफलत्वेन यः इत्यस्ति किल यः पुनरेकम् इति अस्ति यः पुनरेकं त्रिमात्रेण ओङ्कारेण अभिध्यायीत स तेजसि सूर्ये सम्पन्नः चतुर्मुख ब्रह्मोपदेश योग्यत्वं तादृश ध्यानवत एव सम्भवति न तु शास्त्रज्ञानवत एवञ्च शास्त्रज्ञानेन अत्र लौकिकगुणा कृत्वा ध्यात्वा चतुर्मुख प्राप्य तदुपदेशेन पुरुषमीक्षते इति अभिमतो अर्थः अस्मिन् अर्थे कृते वाच्यत्वस्य ईक्षणीयत्वस्य हेतुः तत्र तदुपरि तैरुक्तं किल तत्त्वमार्ताण्डकारैः
अस्तु नाम तर्हि ईक्षणीयत्वं प्रति वाच्यत्वं हेतु स्यात् तर्हि वाच्यत्वश्रुतेः इत्येव उच्यते किमर्थम् ईक्षणीयत्वात् तदयुक्तं सुतत्वाच्च अन्तिमे सूत्रे वाच्यत्वस्य तर्हि पृच्छ्यते तर्हि वाच्यत्वस्य श्रुतत्वात् पौनरुक्त्यं भवति तदेव प्रथमतः उच्यताम् वाच्यत्वस्य श्रुतत्वादिति अन्ते यदस्ति तदेव प्रथमम् उक्तमस्ति प्रथमम् उक्तमस्ति इति ज्ञानीयम् आचार्य अहं तत्त्वमर्थाण्डम् अनुवदामि भवद्भिः कृपया अन्यथा चिन्तनीयम् तदेव अनुवदामि तैः आदिष्टम् अतः अनुवदामि ಈಕ್ಷಣೀಯತ್ವೇನ ಶಬ್ದವಾಚ್ಯತ್ವಂ ಸಾಧ್ಯಂ ಪ್ರಥಮಸೂತ್ರೇ ತಾವತ್ ಶಬ್ದವಾಚ್ಯತ್ವಂ ಸಾಧ್ಯಂ ಈಕ್ಷಣೀಯತ್ವಂ ಹೇತು ಈಕ್ಷಣೀಯತ್ವಂ ನಾಮ ಜ್ಞಾನವಿಷಯತ್ವಂ ಜ್ಞಾನವಿಷಯತ್ವೇನ ಹೇತುನಾ ಶಬ್ದವಾಚ್ಯತ್ವಂ ಕಥಂ ಸಿದ್ಧ್ಯತೆ ಇತಿ ಪ್ರತಿಪಾದಿತಂ ಔಪನಿಷದಸ್ಯ ಪುರುಷಸ್ಯ ಜ್ಞಾನವಿಷಯತ್ವಂ ಶಬ್ದವಾಚ್ಯತ್ವಂ ವಿನಾ ನೋಪಪದ್ಯತೆ ಇತಿ ಹೇತುಃ ತತ್ರ ಈಕ್ಷಣೀಯತ್ವಾತ್ ನಾಮ ಜ್ಞಾನವಿಷಯತ್ವಾತ್ ಶಬ್ದವಾಚ್ಯತ್ವಂ ಸಿದ್ಧ್ಯತೆ ಇತಿ ಶ್ರುತತ್ವಾಚ್ಚ ಇತಿ ಸೂತ್ರೇ ತು नहि तत्र श्रुतत्वाच्च इति सूत्रे तु शब्दवाच्यत्वसाधकं हेत्वन्तरमुक्तम् अतएव तत्र चकारः समुच्चायितः चकारः श्रूयते श्रुतत्वाच्च इत्यनेन वाच्यत्वस्य श्रुतत्वाच्च शब्दवाच्यत्वम् ईक्षणीयत्वेन हेतुना प्रसाद्य तत् शब्दवाच्यत्वसाधनार्थं हेत्वन्तरमुच्यते श्रुतत्वाच्च इति एवञ्च पुनरुक्तं नास्ति सूत्रयोः नहीं गतिसामान्यस्य श्रुतत्वाच्च आचार्य द्वैतभाष्ये एव अस्ति गतिसामान्यस्य एवञ्च पुनरुक्तिः कदा भवति एक एव विषयः सूत्रद्वयेन प्रतिपाद्यते चेत् तथा नास्ति तत्र साध्यम् एकं युक्ति तु भिन्ने ईक्षणीयत्वं प्रथम आचार्य ईक्षणीयत्वं तावत् वाच्यत्वेन श्रुतौ पर्यवस्यति भवद्भिः किम् उच्यते प्रथमतः ईक्षणीयत्वं तावत् औपनिषदस्य पुरुषस्य वाच्यत्ववृत्तिं विना न सम्भवति किञ्चित् श्रूयतां प्रथमसूत्रेण इदमुच्यते ब्रह्म शब्दवाच्यम् ईक्षणीयत्वात् श्रुतत्वाच्च इति सूत्रे ब्रह्म शब्दवाच्यं वाच्यत्वेन श्रुतत्वाच्च ब्रह्मणः वाच्यत्वम् उभयत्रापि साध्यम् एकत्र हेतुः ईक्षणीयत्वम् अपरत्र हेतुः वाच्यत्वस्य श्रुतत्वम् एवञ्च पुनरुक्तिः सर्वथा नास्ति खलु इदानीं प्रथमतः इदानीं यद् वाच्यत्वं सिद्धं तत्र का अनुपत्तिः जाता उच्यते तत्र अभ्युच्चयुक्तिः उच्यते भवति किं दार्ढ्यार्थम् अनेके हेतवः उच्यन्ते अन्यथा चकारो न स्यात् तत्र चकारः न स्यात् वाच्यत्वं तत्र तत्त्वमार्ताण्डकारैः किं पृच्छ्यते वाच्यत्वं साक्षादेव श्रूयते एवं नहीं श्रुत्योर्विरोधः नास्ति श्रूयताम् नहीं श्रुत्योः विरोधः तत्र श्रुत्योः कुत्र विरोधः अस्ति भवद्भिरेव प्रतिपादितम् अशब्दम् इत्यत्र शब्दः वाच्यत्वं न प्रतिपाद्यते ಮುಂದಿನ ಕಾರ್ಯಕ್ರಮ ವಿದ್ವಾಂಸರ ಉಪನ್ಯಾಸ ನಡೆಯುತ್ತದೆ.